सीतापदे राम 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 श्री राम नाम संगीतम की जय। श्रीमद भागवत भगवान की जय। श्रीमद भागवतத்துல 10வது ஸ்கந்தம் பூர்த்தி பண்ணிட்டோம். 90 அத்தியாயம். 11வது ஸ்கந்தம் முதல் அத்தியாயம் பாராயணம் பண்ணோம். கோபிகா ஜீவன ஸ்மரணம் கோவிந்தா கோவிந்தா ஜெய ஜானிகாந்த ஸ்மரணம் ஜெய ஜெய ராம ராம राम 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 जय राम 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 जय। श्रीमद् भागवतम 11வது ஸ்கந்தம் படிக்கலாம். ஓம் நமோ பகவதே வாசுதேவாய. ஸ்ரீமத் பாகவத மகாபுராணத்துல 11வது ஸ்கந்தத்துல 13 அத்தியாயம் பாராயணம் அம்சாக்கியனத்தோட இன்னைக்கு பூர்த்தி. அது வரைக்கும் படிக்கணும், பாராயணம் பண்ணலாம். அது ஏகாதச ओम नमो भगवते वासुदेवाय। श्रीमद् भागवत महापुराणम् एकादश स्कन्धः अथ प्रथमोऽध्यायः। श्री बादरायणिरुवाच कृत्वा दैत्यवधं कृष्णः सरामो यदुभिर्व्रतः भुव अवतारयत् भारमभविष्टं जनयन् कलिमं ये कोपितः सुबहु पाण्डुसुधा सुभसपत्नैर् हेरणः चक्र सपत्नैत्युद्हेलन नगचक्रहणादिभिस्तत् नगचक्रहणादिभिः चक्र सत् पाण्डुसुधाः सपत्नैत्युद्हेलनगचक्रहणादिभिः स्तान् कृत्वा निमित्तम् इतरेतरतः समेतान् हत्वा नृपान् निरहरत् क्षितिभारमेशः भूपालराज प्रतना यदिभिर निरस्य गुप्तः स्वगुभिर अचिंतयत अप्रमेयः मन्ये आवणिर्नडो गदो अप्यगदम हि भारम यत्यादवं कुलमः अविशक्यमास्ते नैवं यदा परिभव अस्य भवेत् कथञ्चित् मत्संशयस्य विभुवन् अहणस्य नित्यम् अन्धकलिं यदुकुलस्य विदाय वेणुस्तम्भस्य भक्ष्णिमिव शान्तिमुपैदिताम् एवं व्यवसितराजन् सत्यसङ्कल्पेश्वरः सावव्याजने विप्राणं सञ्जह्रे स्वकुलं विभुः स्वमूर्त्यां लोकलावण्य निर्मुक्त्या लोचनं तृणां गीर्भिस्तः स्मरणां चित्तं पादिस्थानि क्षदां क्रियाः आचित्य कीर्तिमः सुश्लोकं विदत्य शञ्जसा गौ तमो अणयः तरिष्यन्तीत्यखात् स्वं पदमेश्वरः राजवाच ब्रह्मण्याणं पदान्याणं नित्यं वृत्तोपसे विनाम प्रसाभः कदम अभूत वैष्णव कृष्ण चेतसाम यन्निमित्त सवै साभो यात्रुसो त्वज सत्तमः खदमेकात्मनां वेदः एतत् सर्वं तपतस्पन्मे शेषगोवाच विप्रतभो सकल सुंदर सन्निवेशं कर्माचरण भवि सुमङ्गलम् आप्तगामः आस्ताय धाम रममाण उदारि कीर्तिः संहर्तमैच्छद कुलम स्थितकृत्यशेषः कर्माणि पुण्य निबहानि सुमंगलानि गाय जगत् कलिमल अपहराणि तत्वा कालात्मना निवसता यदुदेव गेहे पिंडारकं समगमन् मुनयो निसुष्टः विश्वामित्रासित कण्भः दुर्वास प्रगरंगिराः कन्या कश्यपो वामदेव त्रिवसिष्ठो नारदादयः क्रीडन्तस्तान् उपव्रजः कुमार यदुनन्दनः उपसंगृह्य अप्रचुर विनीतवत् ये वेषयित्वा स्त्री वेषैः साम्बं जाम्बवती सुदं एषा पृच्छति वो विप्रः अंतर्वत्नी असिदेक्षणा प्रश्नं विलज्जति साक्षात् प्रप्लुता अमोघ दर्शनाः प्रसोष्यन्ति पुत्रकामा किंस्वित् सञ्जनयिष्यति एवं प्रलप्ता मुनयस्ताणुचोकुविदान्व जनयिष्यति वो मत्तः मुसलं कुलनाशनं तर्चत्वा अधिसन्द्रस्तः विमुच्य सवसोदरम साम्बस्य तादृशस्तस्मिन् मुसलम कल्भयस्मयं किं कृतं मन्दवाक्येनः किं वदिष्यन्ति नो जनाः इति विफलिता गेहान् आदाय
मुसलम यो तच्चोपनीय सदसि परिम्लाण मुखर्षिः नाग्नः आवेदज्ञानचक्रुः सर्वयादव सन्निधौ श्रुत्वामोहं विप्रसापं दृष्ट्वा च मुसलं नभः विस्मिता भयसन्त्रस्ता बभूवुर्द्वारकगसः तच्चोणयित्वा मुसलं यदुराजस्य आहुगः समुद्रसरले प्रास्यल्लोहं चास्य अवशेषितम् अस्य मत्स्य अकस्यल्लोहं चूर्णानिः तरलिस्ततः मुह्यमानानि वेलायं लग्नान्यासन्न विकलैरगः मत्स्यो गृहीतो मत्स्यग्निर्जालेन निःसहर्णवे रस्योदर्गतं लोहम सल्ये लुप्तको अकुरुत् भगवज्ञाद सर्वार्थ ईश्वरापि ततन्यदा कर्तुं नैच्छत् विप्रशापं कालुरूपी अनुमोदत श्रीमद्वासुदेव महापुराणे परमहंससंहितां एकादशस्कन्धे प्रथमोऽध्यायः गोपिकार्जुनस्मरण गोविंद गोविंद जय जानिकान्तस्मरण जय जय राम राम। अथ तृतीयोऽध्यायः श्रीशुकोवाच गोविंद भुजगुप्तायां द्वारवत्यां पुरतः आवास्य नारदो अभीक्ष्णम् कृष्णोपासनलालसः कोणराजन् इन्द्रियवान् उमगन्त शरणाम्बुजं न भजत् सर्वदो मृत्युन् उपास्यम् अमरोत्तमैः तमेकदा तु देवर्षि वसुदेव गृहागतम् आर्चितं सुखमासीनम् अभिवाद्येदम् अब्रवीत् वसुदेवोवाच भगवन् भवतो यात्रः स्वस्तये सर्वदेहिनां कृपणानां यदा वित्रोत्तमश्लोकपत्रं बोधनां देवचरितं दुःखाय च सुखाय हि साधनं तादृशाम् अच्युता आत्मनां भजन्ति ये यदा देवान् देवा अभि तदैवदान् छायैव कर्म सचिवाः साधवो दिनवत्सरः ब्रह्मस्तादापि पृच्छामो धर्मान् भागवतांस्तव या श्रुत्वा श्रद्धया मर्त्यमुच्येत सर्वतोपयात् अहं किल पुराणन्तं प्रचातो भुवि मुक्तिदम् अभोजयं न मोक्षाय मोहितो देवमाया यदा विचित्रव्यसनात् भवद्भिर्विश्वतोपयात् मुच्यमह्यञ्जसै वार्ता तदा न साधि सुब्रतं श्रीशुवाच राजन्देवं कृत प्रश्नो वसुदेवेन धीमदा वेदस्तमाह देवर्षिर्हरेः संस्मारितो गुणैः नारदोवाच सम्यक् एतत् व्यवसितम् अभवतः सात्वदर्शव यत्पच्यस्य भागवतान् धर्मस्त्वं विश्वभावनान् सुधा अनुपठितो द्यात् आतृतो वा अनुमोदितः सत्यपुणादि सद्धर्मदेव विश्वद्रुहो अभिः त्वया परमकल्याणः पुण्यश्रवणकीर्तनः स्मारितो भगवानत्य देव नारायणो मम अत्र कुदहृतिमिमं इतिहासं पुरातनम् आश्रवणं च संवादं वेदैकस्य महात्मनः प्रियवदनाम सुतो मनोः स्वायम्भुवस्त्ययः दस्याग्नित्रस्ततो लाभिर्वृषभस्तत्सुतः स्मृतः तमाहुर्वासुदेवं समं मोक्षधर्मविवक्षया अवतीर्णं सुतशतं तस्यासित् ब्रह्मपारगं तेषामै भरतो ज्येष्ठो नारायणपरायणः विख्यातं वर्षमेतत् यं नाम्ना भारतम् अद्भुतम् स भक्तवाहं त्यक्त्वा मम निर्गतस्तपसा हरिम् उपासीनस्तत्पतिभिं लेपे वै जन्मविस्त्रिभिः देशं नवनवद्वीपपदयो अस्य समन्ततः कर्मतन्त्रप्रणेदार एकाशीतित्वजातयः नवा भवन् महाभागा मुनियो ख्यर्तनिशंसिनः श्रमणवादरसुना आत्मविद्याविशारदाः कविर्हरिरन्तरिक्षः प्रबुद्ध पिप्पलायनः आविर्होत्राद द्रमिणश्चमसः करभाजनः दयेदेः भगवद्रोमं विश्वं सदात्मकम् आत्मना अव्यतिरेकेन पश्यन्तवचरन् महिम अव्यहदेष्ट कदयः सुरसिप्तसात्य गन्धर्वयक्षनरकिन्नर नागलोकान् मुक्तचरन्ति मुनिचरणभूतनाद विद्याधरत्युज गवां भुवनानि कामं दयगता निमे शत्रुम् उपजग्मुर्यदृक्षया विदायमानं ऋषिभिर् अजनाभे महात्मनः तान् दृष्ट्वा सूर्यसङ्गासं महाबाहवदं नृप यजमान अग्नयो विप्रः सर्वे योपदस्थिरे विदेहस्तान् अभिप्रेत्य नारायणपरायणान् विदः सम्बोधयन् चक्रे आसनस्थान् यथार्हतः दानरोचमाणान् स्वरुचः ब्रह्मपुत्रोपमान् नव अप्रच्छ परमप्रीतः प्रश्रया वणतो नृपः विदेह उवाच वन्दे भवत साक्षात् पार्षदानवो मधुर्तुषः विष्णुर्बोधाने लोहनम पावनाय चरन्ति दुर्लभ मानुष देहो देहिनं क्षणभङ्गुरः तत्रापि दुर्लभ मन्दिरे वैकुण्ठप्रिय दर्शनम् अदा आत्यन्तिकं क्षेमं पृच्छामः पवद अडकाः संसारे अस्मिन् क्षणात् अपि सत्सङ्ग सेवते नृणां धर्मं बाहवदान ब्रूद यदिनः श्रुतये श्रमं ते प्रसन्न प्रपन्नाय दास्यति आत्मानम् अप्यजः श्रीनाथोवाच एवं ते निमिना पृष्ठः वसुदेव महत्तमः प्रतिपूज्य अब्रवन् प्रत्य
स सदस्यत्यजम नृपम कविर्वाच मन्य अवदच्छद्भयम् अच्युतस्य पादं उपासनमत्र नित्यमुत्पक्तबुद्धिर् असदात्मभावात् यस्वात्मना यत्र निवर्तते बिः ये भगवता प्रोक्ता मम उभाय स्यात्मलप्तये अंजपुंसम् अविदुषां वेत्ति भागवतान् हितान् तानस्ताय नरो राजन् न प्रमात्यद हर्षिचित् दावन् निमिल्य वा नेत्रे न स्खलेन्न पदेदिह आयेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा अनुसृतस्वभावात् अरोधयत्यत् सकलं परस्मै नारायणाय यदि समर्पयेत्तत् वयं तदीय अभिनिवेशतः स्यात् ईषदवेदस्य विपर्जय अस्मृतिः तन्मय यादो बुध आपजत्तम भक्तैः यशम गुरुदेवतात्मः अविद्यमानो अप्यपवादिः त्वयोर्त्यादद्या स्वप्नमनोरथौ यदा तत्कर्म संकल्प विकल्पकं मनोद्बुधो निरन्त्यादवयं तदस्यात् शृण्वन् सुभद्राणि रताङ्गपाणि जन्मानि कर्माणि च यानि लोके गीतानि नामानि ततत्तगानि गायन् विलज्जः विशरे तदासङ्गः एवं व्रतः स्वप्रिय नाम कीर्त्या राम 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 एवं व्रतः स्वप्रिय नाम कीर्त्या चातनो राहो चित्त उच्चैः असत्यतो रोदिति रौदिकायति उन्मादवन् नृत्यति लोहबाह्यः खं वायुमग्निं शरणं महिं च ज्योतिं श्री सत्त्वानि तदृशो ध्रुवादिन् सरित् समुद्रां च हरे शरीरं यत् किञ्च बोधं प्रणमे तनन्द्यः भक्तिः हरेशानुभवः विरक्तिरन्यत्र चैष त्रिगेककालः प्रवर्त्यमानस्य यथाश्नद स्युः तुष्टिपुष्टिः शतपायु अनुगासम् इत्याच्युताङ्गुलिं भजतो अनुवृत्त्या भक्तिर्विरक्तिर्भगवत् प्रबोधः भवन्ति वे भागवतस्य राजंस्ततः परामशान्तिमुपैति साक्षात् राजवाच अधभागवतं ब्रूद यद्धर्म यादृशो नृणां यदा चरति यत् ब्रूदे ये लिङ्गेर् भगवत्प्रियः हरिर्वाच सर्वबोधश्रिय पश्यत् भगवद्भावमात्मनः बोधानि भगवति आत्मन्येव बाहुतोत्तमः ईश्वरे तदाधीनेषु बालिशेषु तृषस्सुजः प्रेम मैत्री कृपोवेक्षा य करोति स मध्यमः अर्चायां यः हरेः भोजं यः सत्यहेते न तद्भक्तेषु चान्येषु स भक्तः प्राकृत स्मृतः हित्वा अभिन्द्रियैरर्थान् यो न द्वेष्टिन्न हृष्यति कृष्णो मायामिदं पश्यन् स वै बाहुतोत्तमः देहेन्द्रिय प्राणमनोधियं यो जन्माप्ययक्षुद्भय दर्शकृच्छैः संसारधर्मे अविमुह्यमानः स्मृत्य हरिर्भागवत प्रधानः न कामकर्म बेजानं यस्य चेतसि सम्भवः वासुदेवैकनिलयः स वै बाहुतोत्तमः न यस्य जन्म कर्माप्यं न वर्णाश्रमजातिभिः सज्जते अस्मिन् अहं भावो देह वै स हरे प्रियः न यस्य स्वपरहिति इत्यस्वात्मने भावविदा सर्वबोध समसन्तः स वै बाहुतोत्तमः त्रिभुवन विभवहेदवे अप्यहुण्ड स्मृति अजितात्म सुरादिभिर्विमृक्यात् न चलति भगवत् पदारविन्द लवनिमिष अर्थम अभि य सवै वैष्णवाक्रयः भगवद गुरुविक्रम अंग्रे शाखा नखमणिसंत्रिकया निरस्तताभे हृदय कदम उपसेदतां पुनः स प्रपपति चंद्र युवोदिते अर्कदाभः विसजति हृदय न यस्य साक्षात् हरिरवसा अभिहितो अप्यघोगनासः प्रणयरसनयां सुतांग्रिपद्मः स भवति भागवत प्रधान उक्तः श्री हरे नमः शर्म शर्म गोपिकार्जुन स्मरण गोविंद गोविंद अथ तृतीय अध्यायः राजवाच परस्य विष्णुर्य सस्य मायनामपि मोहिनीं मायां वेदितुमिच्छामो भगवन्तो ब्रुवन्तनः नानतृप्त्ये विषन् युष्मत्पचोः हरिकथामृतं संसारतापनिस्तप्तः मध्यस्तप्तापं वेषजम् अन्तरिक्षवाच येभिर्बोधानि बोधात्मः महाभूतिर्महाभुज ससज्जोच्छः वचान्यकात्यः स्वमात्रात्मप्रसिद्धये एवं सृष्टानि बोधानि प्रविष्ट पंचतादिभिः एकदा तसदा आत्मानं विभजज्जुषते गुणान् स बुञ्चनः आत्मप्रत्योदितः प्रभुः मन्यमानमिदं सृष्टम् आत्मानमिह सज्जते कर्माणि कर्मभिः कुर्वन् स निमित्तानि देहभृत्ते तत्तत्कर्मफलं कृष्णन् भ्रमदिह सुखेतरमम् इत्थं कर्म गच्छन् बह्वपत्रवः पुमान् अबोधसम्प्लवात् असर्ग प्रलयावस्नुदे अवशः धातुविप्लव आसन्नः व्यक्तं द्रव्य गुणात्मकम् अनादिनितरः कालः अव्यक्ताया अपगच्छति सदवर्षा क्षणवृष्टिर्भविष्यत् उल्पणा भुवि तत्कालोचितो चितोष्णर्कौ लोकांश्रेण प्रदपिष्यति पातालतलमारभ्यः सङ्घर्षणमुखानलः दहन् ऊर्ध्वशिखौ यश्वक् वर्तते वायुनेरितः साम्वर्तको मेघनौगनो
वर्षति स्म सतं समाह दाराभिहस्ति हस्ताभिर्लीयते शरणे विराटे ततो विराजमुत्सृज्यः वैराज्य पुरुषो नृपः अव्यक्तं विशदे सूक्ष्म निरन्तन इवानलः वायुना हृदगन्ताभूः सरलत्वायु कल्पते सरलं तत्र रसं ज्योतिष्वायोपकल्पते हृदरूपं तत्र तमसा वायो ज्योतिः प्रलीयते हृदस्पर्शो अवकाशिनः वायुर्नभसि लीयते कालात्मना हृदगुणं नभः आत्मनि लीयते इन्द्रियाणि मनोबुद्धिः सह वैखारिकैर्नभः प्रविशन्ति ह्यहङ्कारं स्वगुणैर् अहमात्मनः अहमात्मनि एषा माया भगवता सर्गस्थित्य अंधकारिणी त्रिवर्णवर्णितास्माभिः किं भूयः शोधमिच्छसि राजवाच यदि ताम् ऐश्वर्यं मायां दुस्तरम् अकृतात्मभिः तारन्त्यञ्च स्थूलदेहो महर्षय इदमुच्यतां प्रभुत्व उवाच कर्मणि आरभमाणानाम दुःखहत्यै सुखाय च हर्षत्पाकविकपर्यासं विधुनि चारिणां नृणां नित्यातिथेन व्यत्यनः दुर्लभेन आत्ममृत्युना रसापत्याप्त पशुभिः का प्रीतिः साधिदैश्चलिः एवं लोहं परं विन्त्यान् अस्वरं कर्मनिर्मितं सौदुल्यादिसयत्वंसं यदा मण्डलवर्तिनाम तस्मात् गुरुं प्रपद्येत जिज्ञासो श्रेय उत्तमं शाब्दे परे च निष्णातं ब्रह्मण्योपसमाश्रयं तत्र बाहवदान् धर्मान् शिक्षेत् पूर्वात्मदैवतः अमायया अनुवृत्त्यः ये स्तुष्येत् आत्मदा हरिः सर्वदा मनसा असङ्गमादो संगं च साधुषो दयां मैत्रं प्रश्रयं च बोधेश्वत्त यदोचितं शौचं तपस्तिदीक्षं च मानुस्वाध्यायम् आर्जवं ब्रह्मचर्यम् अहिंसां च समत्वं तन्तुसंख्ययोः सर्वत्रात्मेश्वरान् भिक्षां कैवल्यमणिके ददां विविक्तचेरवसनं सन्तोषं येन केनचित् श्रद्धां भागवते शास्त्रे अणिन्तामन्यत्र चाभिः मनोवाक्कर्मदण्डं च सत्यं समतमापि श्रवणं कीर्तनं ध्यानं हरिरद्भुतकर्मणः जन्म कर्म गुणानं च तदत्तः अखिलचेष्टितं इष्टं दत्तं तपो जप्तं व्रतं यच्चात्मनः प्रियम् दारान् सुदान् गृहान् प्राणान् यत् परस्मै विनिवेदनम् एवं कृष्णात्मना देशो मनुष्येषु सौहृदं परिचर्यां चोभयत्र महोत्सन्दोष साधुषु परस्परानुगतनं पावनं भगवत्यशः मिदोः हृदिर्मिदस्तुष्टिः निवृत्तिर्मिद आत्मनः स्मरन्तः मिदो अगोगहरं हरिं स्मारयन्तश्च मिदो अगोगहरं हरिं भक्त्या सञ्जातीया भक्त्या विप्रत्य उद्बुलगां दणुं क्वचित् रुदन्ति आच्युतचिन्तया क्वचित् तासन्ति नन्दन्ति वदन्ति अलौकिकाः नृत्यन्ति गायन्ति अनुशीलयन्ति च भवन्ति तुष्टिं परमयत्य निर्वृतः इति भागवतान् धर्मान् शिक्षन् भक्त्या तदुत्तया नारायण परो मायाम् अंजस्तरति दुस्तराम अजोवाच नारायण अभिधानस्य ब्रह्मणः परमात्मनः देष्टामर्हते न वक्तुं योऽयं हि ब्रह्मवित्तमः पिपलायन उवाच सिद्धद्भव प्रलयहेतुर अहेतुरस्य यस्वप्न जागर सुषुप्तिषु सद्बहिश्च तेहेन्द्रियासु हृदयानि चरन्ति येन सञ्जीवितानि ततवेहि परं नरेन्द्र नैदन् मनो विशति वा हुत चक्षुरात्मा प्राणेन्द्रियाणि च यदा अनलमर्चिष स्वाहा शब्दभिः बोधक निषेधतया आत्ममूलम् अत्योक्तमाह यदृतेन निषेधसिद्धिः सत्त्वरजस्तमिधिः त्रिवृत्ति एकमादौ स्वत्र महान् अहमिति प्रवदन्ति जीवम् ज्ञाने क्रियार्थ फलरूप दयोरशक्ति ब्रह्मैव बाधि सदस्य दयो परं यत् आत्मा जचा न मरिष्यति नैददे असौ न क्षीयते सवर्णवित्त व्यभिचारिणां हि सर्वत्र सस्वत्र अणवान् उपलब्धि मात्रं प्राणो यतेन्द्रिय बलेन विकल्पितं सत् अन्येषु पेषुषु तरुषु अविनिश्चितेषु प्राणो हि जीवम् उपदापति तत्र तत्र सन्नि यतेन्द्रिय गणे अहमिच्च प्रसुप्ते कूटस्थ आशयं हृदि तदनुस्मृतिर्नः यर्ह्यब्जनाभचरणैशनं योर्भक्त्या चेदो मलानि पितमेत् गुणपर्वजानि तस्मिन् विशुद्ध उपलभ्यता आत्मतत्त्वं साक्षात् यदा अमलतृषोः सवितृप्रकाशः राजवाच कर्मयोगमदन्नः पुरुषो येन संस्कृतः विधीयेहासु कर्माणि निष्कर्म्यं विद्यते परम् एवं प्रश्नं ऋषीन् पूर्वम् अपृच्छम् पितरन्तिके न प्रभन् ब्रह्मणः पुत्रस्तत्र कारणमुच्यताम् आविर्होत्रम् उवाच कर्म अकर्म विकर्मेधि भेदवादन लौकिकः वेदस्य च स्वरात्मत्वात् तत्र मुह्यन्ति सूरयः परोक्षवादो वेदोऽयं बालानाम् अनुशासनम्
कर्ममोक्षाय कर्माणि विदत्ते शगदं यदा आचरेत् यस्तु भगवदुक्तं स्वयं अज्ञो अजिनेन्द्रियः विकर्मणा ह्यधर्मेणः मृत्युर्मुपैति सः वेदोक्तमेव कर्वाणः नित्संग अर्पितम् ईश्वरे नैष्कर्म्यं लभते सिद्धिं रोचनात् फलश्रुतिः याश हृदय क्रन्दं निर्जहीर्षु परात्मनः विद्नोपचरेत् देवं तन्द्रोक्तेन च केशवं लब्धानुग्रह आचार्यात् तेन सन्दर्शितागमः महापुरुषम् अप्यच्यन् मूर्त्या अभिमदय आत्मनः शुचिः सम्मुखमासीनः प्राणसंयमनादिभिः पिण्डविशत्य संन्यास तदरक्ष अर्चयत् हरिम् आच्चाद हृदये चापि यदा लब्धोपचारिकैः रव्यक्षित्य आत्मलिङ्गानि निष्पाद्य प्रोक्ष्य चासनम् पात्यादीन् उपकल्प्यात् सन्निधाप्य समाहितः हृदादिभिः कदन्यासो मूलमन्त्रेण चार्चयत् साङ्गोपाङ्गां सभाषदं तां मूर्तिं स्वमन्त्रतः पात्यार्घ्य आचमनीयात्यैः स्नानवासो विभूषणैः कन्दमाल्यक्षत शग्भिर्धूपदीपोपहारैः साङ्गं सम्भोज्य विधिवत् स्तवैः स्तुत्वा नमेत् हरिम् आत्मनं तन्मयं ध्यायन् मूर्तिं सम्भोजयेत् हरेः शेषमादाय सरसे स्वदाम्नि उद्वास्य सत्कृतम् एवम् अग्न्यार्कद्वयादौ अदितौ हृदये चयः यदिस्वरम् आत्मानम् अचरान् मुच्यते हि सः श्री हरे नमः शर्म गोपिका चरणस्मरणं गोविन्द गोविन्द। अथ चतुर्थाध्यायः राजोवाच यानि यानि कर्माणि यैर्यैः स्वच्छन्द जन्मभिः चक्रे करोति कर्ता वा हरिस्तानि ब्रुवन्तु नः। त्रिमिळुवाच यो वा अनन्तस्य गुणान् अनन्तान् अनुक्रमिष्यन् सद् बालबुद्धिः रजांसि भूमिर्गणयेत् कथञ्चित् कालेन नैवायिकशक्तितां नः। बोधिर्यदा पञ्चभिः आत्मसृष्टिः पुरं विरचय्य तस्मिन् स्वांसेन विष्टः वृषाभिधानम् अवाप नारायण आदिदेवः यत्कार्येष भुवनत्रये सन्निवेशो यस्येन्द्रियस्तन् उपप्लुताम् उभयेन्द्रियाणि ज्ञानं स्वतः स्वसनतो बलमोज इह सत्त्वादिभिः स्थितिलयोद्भव आदिकर्ता। आदौ अवच शतश्रुति रजसास्य भाग्ये आदौ अवुच्छतश्रुति रजसास्य सर्गे विष्णुस्थितः यद्वदिरध्वजधर्मसेतुः रुद्राप्ययाय तमसा पुरुषस्य आत्यः युद्धद्भवस्थितिलया सततं प्रजासु धर्मस्य दक्षदुहितर्यजनिष्ठ सुमूर्त्यां नारायण नर ऋषि प्रवरः प्रसन्तः नैष्कर्म्य लक्षणमुवाच चचार कर्म ये अत्याविचास्त ऋषिवर्य निषेविदाङ्कुरिः इन्द्रो वशङ्क्य मम धाम निजकृक्षदीति कामन्ययुङ्क्त सकणं स वदर्युवाक्यं गत्वाप्सरो गणवसन्त सुमन्त वादिः स्त्रीवेक्षणो शिविर अविद्यत् अदन्महिज्ञः विज्ञाय चक्रगदमक्रमम् आदिदेवः प्राह प्रहस्य गतविस्मय ये जमानान् मा वैष्णव मदनमारुतदेववत्तः कृष्णेदनो बलिमशून्यमिमं गुरुत्वं एत्तं ब्रुवत्य अभयदे नरदेवदेवः सवृढनम्रशिरसः सुकृणं तमुचुः एत्तं ब्रुवत्यभयदे नरदेवदेवः सवृढनम्रशिरसः सुकृणं नमो तमुचुः नैदत्विभुः त्वयि परे अविकृते विचित्रं स्वरामधिर् अनिगारणत पादपत्ने त्वां सेवतां सुरकृतः बहव अन्तरायः सौख विलङ्क्य परमं अजतं पदं ते नान्यस्य बर्हिषु बलिन् तददः स्वपाकान् दत्ते पदं त्वम् आविता यदि विघ्नमूर्त्नि श्रुततित्राल गुणमारुत जह्य शैष्ण्यान् अस्मान् पार जलदीन् अधिदीर्य केचित् पुरदस्य यान्ति विपुलस्य वसं पदे गोर्मच्यन्ते दुश्चरतपश्च ऋतुसृजन्ति इति प्रकृणतां तेषां सुयोः अत्यद्भुतदर्शनाः दर्शयामास शुश्रूषां स्वर्चितः कुर्वधिर्विभुः देवानुचरः दर्शा श्रियः श्रीरिवरूपिणिः सगन्तेन सुमुहुस्तासां रूपोदार्य हतश्रियः तानाः देवदेवस्य प्रणदान्य रहस्यन्यभः आसां वेहदमां भुङ्क्त्वां सवर्णां स्वर्गभूषणां
ओमित्यादेशमादाय नत्वा तमसूरवन्तिनः पूर्वसीम् अप्सरः श्रेष्ठ पुरस्कृत्य दिवं जयो इन्द्रायाणं ये सदस्य शृण्वतां त्रिदिवौ वसाम् ओच नारायणा बलम सक्रस्त तथा स विस्मितः हंसस्वरूप्य अवदत्त अच्युत आत्मयोगं तत्तु कुमार ऋषभः भगवान् पिता नः कृष्ण शिवाय जगदं कलयावतीर्णस्तेनाकृत मधुपिता श्रुतयो हयास्ये प्रोक्ताप्यये मणुर्इलौषधयश्च मत्स्ये क्रोडे क्रोडे हदो दिति च उत्तरतः हंबस क्ष्मां कौर्मे हेतुदो अत्र अमृतोन्मतने सौपृष्टे ग्राहात् प्रवण्ण विपराजम् अमुञ्चतार्थं संस्तन्वतो अप्तिपतितन् श्रमणान् ऋषिंश्च सकृं तमसि प्रविष्टम देवश्रीः असुरगृहे निपिहितो अनाथः जज्ञे असुरेन्द्रम् अपयाय सदां ऋषिमे देवासुरे यदि चितैत्यपदेन सुरात्ते आत्मान्तरेषु भवनान् यददात् कलाभिः भूत्वा दवामन इमाम् अहरत् बलेक्ष्मां याञ्छाञ्चलेन समदात् अधिदेहे सुदेभ्यः निक्षत्रियाम् अकृत कां च त्रिशब्द कृत्वा रामस्तः हेय कुलाप्ययं मार्गवाग्निः सप्ति भवन्त दशवक्त्रमहर्णव षडङ्गं सीतापतिर्जयति लोकम् अलक्ष्णकीर्तिः सीतापतिर्जयति लोकम् अलक्ष्णकीर्तिः जय जानकांत जय जय राम राम भूमिर्भरावदरणाय यदुष्वजन्मः जात करिष्यति विसुरैरपि दुष्कराणे वादिर्विमोहयति यत्कृत अददर्शान् सूत्रान् खलु क्षितिपुरहो न्यहलिष्यन्ते एवं विधानि कर्माणि जन्मानि च जगत्पतेः भूरिणि भूरि यशसो वर्णितानि महापुज श्रीहरे नमः शं गोपिकार्जुन स्म गोविन्द गोविन्द। अथ पंचमो अध्यायः राजवाच भगवन्तं हरिं प्रायो न भजन्तात्मवित्तमः देशम् अशान्तकामाणां का निष्ठाभिजितात्मनां चमसोवाच मघबाहुरुपादेभ्यः पुरुषस्य आश्रमे हि सः चत्वार चक्षुर्वर्णः पुनर्विप्रादिकः पृथक् येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरं न भजन्त्य अवजानन्ति स्थानात् भ्रष्टा प्रतन्त्यतः दूरे हरिकदा केचित् दूरे च अच्युतकीर्तनः स्त्रियसूत्रादिकश्चैव दे अनुगम्य भवतुषां विप्रराजन्य वैश्यो यच हरे स्वाप्ताय पदान्तिकं सौदेन जन्मनादाभिः मुह्यन्त्याम्नाय वादिनः कर्मण्यहो विदाः स्तप्त मूर्खा पण्डितमरणः वदन्ति चाडुकानुमूढा अयामभ्य विरोत्सुकः रजसा घोरसङ्कल्पः कामः अहिमन्यवः ताम्बिकामरणः पापः विहरन्त्याच्युतप्रियान् वदन्ति ते अन्योन्यम् उपासितस्त्रियो गृहेषु मैदन्यपरेषु चाशुषः यजन्त्यसृष्टान् अभिधान दक्षिणं वृत्यै परमक्रान्ति पशुन् अदत्वितः श्रिया विभूत्य अभिजनेन विद्ययः त्यागेन रूपेण बलेन कर्मणा जातस्मयेनान्तदीयः सहेश्वरान् सदो अवमन्यन्ति हरिप्रियान् खलः सर्वेषु सस्वत् धनुपृत्स्वस्थितं यदा कामात्मानम् अभीष्टमीश्वरं वेदोपगीतं क्षणः शृण्वते अभूता मनोरथनं प्रवदन्ति वर्तया लोके व्यवायामि आमिषम् अत्यसेव लोके व्यवाय आमिषमत्यसेवा नित्यस्तु जन्तुर्न हि तत्र चोदना व्यवस्थितस्तेषु विवाहयज्ञस्वराग्रहिरासु निवृत्तिरिष्टा धनं च धर्मैकफलं यतो वै ज्ञानं सविज्ञानम् अनुप्रशान्ति गृहेषु युज्यन्ति कलेवरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यं यद्दुराणपक्षः विहितः सुरायस्ततः पशुरालपणं न हिंसा एवं व्यवाय प्रतिया न श्रद्धा एवं विशत्वं न विदुः स्वधर्मम् ये त्वनेवं विदो असन्तस्तप्तः सदभिमानिनः पशुन् दृश्यन्ते वृषभतः प्रेत्य खादन्ति देशतान् तिषन्त परकायुष्य स्वात्मानं हरिमेश्वरं मृतिगे साणुपन्ते अस्मिन् पथस्नेह पतन्त्यतः ये कैवल्यम् असम्प्राप्ता ये चादिताश्च मूढताम त्रैवर्गिका अक्षणिका आत्मानं खादयन्ति ते यद आत्महनो अशान्तः अज्ञाने ज्ञानमानिनः सीदन्त्य अकृतगत्या वहि कालत्वस्त मनोरथः हेत्वाध्याय
हित्वात्यायास हित्वात्यायास रचित गृहपत्य सुहृत् हित्वात्यायास रचित हित्वात्यायास रचित गृहपत्य सुहृच्छ्रयः तम विशन्ति अनिच्छन्त वासुदेव परामुखः राजोवाच कस्मिन् काले स भगवान् किं वर्णः कीदृशो रविः नाम्ना वः केन विधिनः पूज्यते तदिहोच्यतां खरवाजनुवाच कृतं त्रेधा द्वापरं च कलिरित्येषु केशवः नानावर्णविदाकारोः नानैव विधिनिज्यते हृदये शुक्लसदुर्बाहुर्जटिलो बल्गलाम्बरः कृष्णार्जुनोपि दाक्षान् विप्रतदण्डकमण्डलं मनुष्यास्तु तथा सन्ता निर्वैर सुहृत समः यजन्ति तपसा देवं समेन च तमेन च हंस सुवर्ण वैकुंठ धर्म योगेश्वर अमलः ईश्वर पुरुषः व्यक्तः परमात्मेति गीयते त्रयदायां सप्तवर्णासो चतुर्बाहुस्त्रीमेकलः हिरण्यकशस्त्रयात्मा शुक्वात्युपलक्षणः तं तदा मणिजा देवं सर्वदेवमयं हरिम् यजन्ते विद्यया त्रयः धर्मिष्ठः ब्रह्मवादिनः कृष्णेक्षः पृष्टिकर्पः सर्वदेव उरुक्रमः वृषागभिर्जयन्तश्च उरुगाय युधिर्यते त्वावरे भगवन् श्यामः ईदवासा निजायुधः श्रीवत्सादिभिरङ्गैश्च लक्षणैरुपलक्षितः तं तदा पुरुषं मत्यां महाराजोपलक्षणं यजन्ते वेदतन्त्राभ्यां परं विजिज्ञासवो नृप नमस्ते वासुदेवाय नमः संकर्षणाय च प्रत्युम्नाय अनिरुद्धाय दुभ्यं भगवते नमः नारायणाय हरे नारायणाय ऋषिये पुरुषाय महात्मने विश्वेश्वराय विश्वाय सर्वभूतात्मने नमः यदि त्वापरे ऊर्विषः स्तुवन्ते जगदीश्वरं नानातन्त्रविधारण कलावपि यदा शृणु कृष्णवर्णं तृषाकृष्णं साङ्गोभागास्त्रपार्षदं यक्षैः सङ्कीर्तनप्रायैः यजन्ति हि सुमेधसः श्री हरि वो विगार्जुन जय जानकान्तस्मरण जय जय राम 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 कृष्णवर्णं तृषाकृष्णं साङ्गोभागास्त्रपार्षदं यक्षैः सङ्कीर्तनप्रायैः यजन्ति हि सुमेधसः त्येयं सदा परिपवक्तुम् अभीष्टदोहं तीर्थास्पदं शिवचिन्नुदं शरण्यं नृत्यार्थिकं प्रणतपाल भवाप्तिबोधं वन्दे महापुरुषदे चरणारविन्दं त्यक्त्वा सुदच्छद सुरेप्सित राज्यलक्ष्मीं धर्मिष्ठ आर्यवशसा यतकातरण्यं मायामृगं चैतन्यप्सितम् अन्वतावत् वन्दे महापुरुषदे चरणारविन्दं जय जानकान्तस्मरण जय जय राम राम चरणारविन्दं वन्दे महापुरुषदे चरणारविन्दं वन्दे महापुरुषदे चरणारविन्दं राम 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 वन्दे महापुरुषदे चरणारविन्दं एवं युगानुरूपाभ्यां भगवान् युगवर्तिभिः मज्जर्युज्यते राजन् श्रेय सामेश्वर हरिः कलिं सभाजयन् त्याजः गुणज्ञः सारभागिनः यत्र सङ्कीर्तनेनैव सर्वस्वार्थो अभिलप्यते न ख्यदा परमो लाभः देहिनं भ्राम्यतामिह यदो विन्तेद परमं शान्तिं नश्यति संस्कृतिः तदादृश प्रजाराजन कला विच्छन्ति सम्भवं खलु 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 गलु खलु खलु भविष्यन्ति नारायण परायणः क्वचित् क्वचित् महाराज द्रविडेषु च पुरुषः ताम्रवर्णे नदी यत्र कृतमाला भयस्विनी कावेरी च महापुण्यात् प्रदेशिच्च महानदी ये पिबन्ति जलं दासं मनुजेश्वर वायो भक्त भगवतिः वासुदेवे अमलाशयाः देवर्षि भूताप्तॄणां पितॄणां न किङ्कुरनाय मृदि च राजन् सर्वात्मनया शरणं शरण्यं मदोमुखन्तं परिहृत्य कर्तव्यं स्वपादमनुभजतः प्रियस्यः त्यक्तान् अभावस्य हरिप्रदेशः विकर्म यच्छोत्पदितं कथञ्चित्ते दुनोति सर्वं हृदि सन्निविष्टः नारदवाच धर्मान् बाहवतान् नित्यं स्वत्पादमिथिलेश्वरः जायन्ते येन मुनीन् प्रेतः स्वपत्यायो ह्यपूजयत् तदन्तरतदिरे सिद्धः सर्वलोकस्य पश्यतः राजा धर्मान् उपादिष्टन् अभाव परमां गतिं त्वम् अप्येदान महाभाग धर्मान् बाहुवतान् सुदान् आस्थितः क्षत्रिययुक्तः नित्सङ्गो यास्यसे परम यवयो खलु दम्पत्योर्यशसा पूरितं जगत् पुत्रधामहमत् यत्त्वां भगवान् ईश्वरो हरिः दर्शनालिङ्गमालाभिः दर्शनालिङ्गनालाभिः शयनासन भोजनैः आत्मावां पावेद कृष्णं पुत्रस्नेहं प्रकुर्वतः वैरणद्यं द्रुपदः शिशुपाल पौण्ड्र साल्वादयं प्रतिविलास विलोकनात्यैः ध्यायन्त आकृतियः शयनासनादौ तत्साम्यम् अनुरक्तधियं पुनः किं
महाभत्य बुद्धिमकृताः कृष्णे सर्वात्मनेश्वरे माया मनुष्य भावेन उड़ेश्वर्ये परे अव्यये भूभारसुरराजन्ये हन्तवे गुप्तये सदाम् अवतीर्णस्य निवृत्तिः यशो लोके विदन्यते। श्रीशुकोवाच एतत् श्रुत्वा महाबाहो वसुदेवो अधिविस्मृतः देवकीं च महाबाह जहुदुर्मोहमात्मनः इतिकासमं पुण्यं धारयति यः समाहितः स विदुयेह शमनं ब्रह्मपूजाय कल्पते श्री हरिनमः गोपिका गोविंद गोविंद। आद षष्ठाध्यायः। श्रीशुकोवाच अद ब्रह्म आत्मजय देवः प्रजयशैरावृतो अप्यगात्। श्रीशुकोवाच अद ब्रह्म आत्मजय देवः प्रजयशैरावृतो अप्यगात् अवश्य बोधपप्येष ययुः बोधगणैर्कृतः इन्द्रमरुद्भगवान् आदित्य वसवो अश्विनौ प्रभव अंगिरसो रुद्रः वैश्वः सात्यश्च देवतः गन्धर्वाप्सरसो नागाः सिद्धचारणगुह्यकाः ऋषिकेऽप्यतराश्चैव स विद्याधर किन्नरः द्वारकामुपसंजग्मुः सर्वे कृष्णदुरुक्षवः वपुषा येन भगवान् नरलोकमनोरमः यशो विदेन रोगेषु सर्वलोकमलाभहं तस्यां विप्राजमाननायां समृद्धायां महद्भिः व्यचक्षदा अवितृप्ताक्षः कृष्णम् अद्भुतदर्शनं सुगत्योनो उपगैर्माल्यश्चादयन्तो यदुत्तमं कीर्भिश्चित्रपदात्ताभिस्तुष्टुर्जगदीश्वरम् देववचो नतास्मदेनाद पदारविन्दं उत्तीन्द्रिय प्राणमनोवचभिः यच्चिन्त्यते अन्तर्हृदि भावयुक्ते मुमुक्षुभिः कर्ममयोर्भाषात् त्वं मायया त्रिगुणिया आत्मनि दुर्विभाव्यं व्यक्तसुजस्यावसि लुम्पसि तद्गुणस्तः नैदर्भवान् अजित कर्मभिरज्यते पै यस्य सुखे अव्यवहिते अविरतो अणवत्यः शत्रुनृणं न भवेत् तदेत्य दुराशयनं विद्यासुताद्येन दानतपक्रियाभिः सत्त्वात्मनां वृषभदे यशसि प्रवृत्त सत्सत्तया श्रवण संप्रतया यदा स्यात् स्यान्नस्तवाङ्घ्रि अशुभाशय धूमकेतुः क्षेम यो मुनिवर आत्र हृदयोक्ष्यमाणः यः सात्पते समविभूतया आत्मबद्भिर्व्यूहे अर्चित संवर्णसः स्वरदिक्रमाय यशन्त्यते प्रयदपाणिभिर् आत्मराक्ष्णव त्रयः निरुक्त विदिनेश हविर्गृहीत्वा आध्यात्मयोग उदयोगिभिर् आत्ममायां जिज्ञासुभिः परमभागवतैः परिष्टः पर्युष्टयादविवहो वनमालयेयं संस्पत्तिनि भगवतिः प्रतिपत्नि वत्सिः सुप्रीणितम् अमूल्यार्हणम् आददन्नो भूयात् सदाङ्ग्रि अशुभाशयं धूमकेतुः केतुस्त्रिविक्रमयुधस्त्री पदाघो यस्ते भयापयं हरो असुरदेव चम्बोः स्वर्गाय साधुषु कलेश्वितराय भूमन्न पादपुनादु भगवन्न भजतामहं नः नस्योदगाव इव यस्य वशे भवन्ति ब्रह्मादयस्तनुभृदो मुद्रात्यमाणाः कालस्य ये प्रगतिपुरुषयो परस्य संतस्तनोद् चरणः पुरुषोत्तमस्य आस्यासि हेतु उदयस्थिति संयमाणम् अव्यक्तजीवम् अहतामपि कालमाहुः सो अयं त्रीणाभिर् अखिलावचये प्रवृत्तः कालो गभीररये उत्तम पुरुषस्त्वं तत्तपमं समुदिगम्य यया स्ववीर्यं दत्ते महान्तमिव गर्भम् अभोगवीर्यः सोऽयं दयानुगत आत्मनः अण्डकोशं हैमं ससज्ज बहिरावरणैः उपेदं तत्तस्तुषश्च जगतश्च भवान् अधीशो यन्मायुयोत् पुनविक्रिययो उपनीतान् आत्माजुषन्नपि ऋषिकपदे न लिप्तो य अन्यस्वतः परिहृतादपि बिभ्यति स्मायावलोक लवदर्शित भावहारी भावहारी भ्रूमण्डल प्रहित सौरद मंत्र सौण्डैः पत्न्यस्तु षोडश सकर्षम् अनङ्ग बाणेर् यस्यन्त्रं विमदितं हरणेर्न विप्यः वेप्यस्तवामृतं खदोदं बहस्त्रीलोक्याः पादावणे च सरितः समलानि हन्तम् आणशमं श्रुतिपुर अंग्रिजम् अंगसंगस्थितत्वयं शुचिशतस्त उपस्पृशन्ति पादराणिर्वाच इत्यभिष्टोय विबुधैः शेष सदत्रितिर्हरिम् आप्यपार्षद गोविन्दं
प्रणम्य अम्बरम् आश्रितः ब्रह्मवाच भूमिर्भारावताराय पुरा विज्ञापित प्रभः त्वमस्माभिर् अशेषात्मं तत्तदैव उपादितं धर्मस्य स्थापितः सत्सु सत्यसन्देशो वैत्वया कीर्तिसदक्षविक्षिप्तः सर्वलोकमलाभः आपदिति यतर्वंशे विव्रतरूपमनुत्तमं कर्मन्युत्तमवृत्तानि हिदाय जगतो अकृताः यानि देह चरितानीश मनुष्यः साधव कलहो शृण्वन्तकीर्तिकेन्द्रश्च तरिष्यन्ति अञ्जसा तमः यद्वंश अवतीर्णस्य भवतः पुरुषोत्तम सरच्छदं व्यधीयाय पञ्चविंशाधिकं प्रभो नादनादे अखिलाधारः देवखाद्य अवशेषितं कुलं च विप्रसापेन नष्टप्रायम् अबुद्धितं तदा स्वधाम परमं यशस्व यदि मञ्जसे लोकपालन पाहि वैकुण्ठे किङ्कराण्ये शिवहणोच अवतारितम् एतन्मह यथातः विपुतेश्वरः कृतं वः कार्यमखिलं भूमिर्भार अवतारितः तदिदं यादवकुलं वीर्यशौर्यश्रियोत्ततं लोकं जगक्षत्ररुत्तं महे वेल एव महार्णवः इत्यसंहृत्य तृप्ताणां यतनां विपुलं कुलं गन्धाप्स्यनेन लोहो अयमुत्पेलेन विनङ्क्षति इदानीं नाश आरतः कुलस्य त्वरसापतः यास्यामहे भवनं ब्रह्मन् एतदन्ते दबाणक शिशुवाच इत्युक्तो लोहनादेन स्वयं बहु पुरणिपत्यजतं सगदेव गणेदेवः स्वधाम समपत्यत आदतस्य महोत्पादान् द्वारपत्यां समुत्थितान् विलोक्य भगवानाः यदवृत्तान् समागतान् श्रीभगवानुवाच एतभ्यः सुमहोत्पादाः वितिष्ठन्तिः सर्वतः सपश्चनः कुलस्यासीत् ब्राह्मणेभ्य तुरत्यः न वस्तव्यम् इहास्माभिर् जिजीविषुभिराजगाः अवासं सुमहत्पुण्यं यास्याम अत्यैव माचरम् यत्र सात्मा दक्षसापात् गृहीतः यक्ष्मणोडुराट्टे हिमन्तकल्पषत् सत्यबेज भूयः फलोदयं वयं च तस्मिन् आप्लुत्य दर्पयित्वा पृतॄन् सुरान् भोजयित्वा ओषिजो विप्राणनानागुणपदान्तसा देशदानानि पात्रेषु शक्तयोक्त्वा महान्ति वै वचनानि तरिष्यामो तानि नौभिर्विवार्णवं शिशुवाच एवं भगवद आदिष्टः यादवः कुलनन्तन पन्तप्रदीयस्तर्शतीर्थं स्यन्तनान् समयोयुजन् तानि ऋक्ष्वत्वः राजन् श्रुत्वा भगवतोदितं दृष्ट्वा अरिष्टानि घोराणि नित्यं कृष्णमनुव्रतः विक्तोपसंकम्प्य जगदाम् जगदामेश्वरेश्वरं प्रणम्य सरसा पादो प्राञ्जलिस्तम् अभाषत उत्तुवाच देवदेवस्य योगस्य पुण्यश्रवणकीर्तन संहृत्य कुलं नूनम लोकं सन्त्यक्षते भवान् यप्रसापं समत्तभिः प्रत्यहन्न यदीश्वरः नाहं तवाङ्घ्रिकमलं क्षणत्वमपि केशवः त्यक्तं समुत्सहे नादस्वदामनयं मामपि रविक्रीडितं कृष्ण ऋणं परममङ्गलम् कर्णवीयशमास्वाद्यः त्यजत्यन्यस्पृहां जनः सयासनाडनस्तान् स्नान क्रीडासनादिषु कथं तं प्रियमात्मनं वयं भक्तस्त्यजेमहि त्वयोभुक्तं स गन्धवासो अलङ्कारचर्चिताः उच्छिष्टभोजनदासस्तव मायं जयेमहि आदरसनाय ऋषयः श्रमण ऊर्ध्वमण्डलः रक्माख्यं दामदे यान्ति शान्तसंन्यासिनो अमलाः वयं तिह महायोगिनं प्रपन्तः कर्मवर्त्मसु त्वत्वार्थः तरिष्यामस्तावके दुस्तरं तमः स्मरन्त कर्तव्यन्तस्ते तदानि गदितानि च गत्युस्मिते क्षण स्वेलि यन्त्रलोक विडम्बनम् शिशुवाच एवं विज्ञापितराजन् भगवान् देवकी सदः एकान्तलं प्रियं नृत्यम् उत्तमं समभाषत श्री हरिनवशं शमः गोपिकार्जुन गोविन्द गोविन्द आद सप्तमाध्यायः श्रीभगवानुवाच यदा तमा महाभागत चिकीर्षितं एव मे ब्रह्मा भवो लोकपालः स्वर्वासं मे अभिकाङ्क्षिणः तच्चिकीर्षितं एव मे ब्रह्मा भवो लोकपालः स्वर्वासं मे श्रीभगवानुवाच यदा तमा महाभागत चिकीर्षितं एव मे ब्रह्मा भवो लोकपालः स्वर्वासं मे अभिकाङ्क्षिणः मया निष्पादितं शत्र देवखाद्यमाशेषतः यदत्तम् अवतीर्णो अहमंसेन ब्राह्मणात्तिनः कुलमहेशापनिर्दग्धं नक्ष्यत्य अन्योन्यविग्रहात् समत्रशब्दमे अक्षज्ञातां पुरीं च प्लावयिष्यति यह्यवायं मया प्रत्यक्तो लोकायमनष्टमङ्गलः भविष्यत्याचरणार्थे साधु खलिनापि निराकृतः न वक्तव्यं त्वयैवेह मया त्यक्ते महीतले जनो अधर्मरुचिर्भद्र भविष्यति खलो युगे त्वं तु सर्वं परित्यज्य स्नेहं स्वजनबन्धुषु
मय्यावेश्य मनः सम्यक् समर्थकविचरस्वकां यदिदम मनसा वाचा चक्षुभ्यां श्रवणादिभिः तत्स्वरं गृह्यमाणं च विद्धि माया मनोमयं वंस आयुक्तस्य नानार्थः ब्रह्मस्य गुणदोषवाक् कर्म विकर्मेधिः गुणदोषधियो विद तस्मात् युक्तेन्द्रियक्रामः युक्तचित्त इदं जगत् आत्मनिक्षस्व विदम् आत्मानं मयि अधीश्वरे ज्ञानविज्ञान संयुक्त आत्मबोधः शरीरिणम् आत्मानुभव दुष्टात्मः नान्तरायैर्विहन्यसे उभयादीतो निषेधन्न निवर्तते गुणबुद्ध्या च विहितं न करोति यदार्पकः सर्वभूतसुखशान्तो ज्ञानविज्ञाननिश्चयः पश्यन् सन्मदात्मकं विश्वं न विगत्यते अयि पुनः शिशुवाच इत्यादिष्टो भगवद महाभागवत नृपः उत्तमः प्रणिपत्यः तत्त्वजिज्ञासुरर्चितं तत्त्वजिज्ञासुरर्चितं योगेश्वर योग विन्यास योग आत्मन् योग संभव निश्चयसाय मे प्रोक्तस्त्याग संन्यास लक्षणः त्याग अयम दुष्कर भूमन् कामान् विषयात्मभिः सुतरां त्वयि सर्वात्मन आभक्तिरिति मे मदिः सोऽहं ममाहमिति मूढमदिर विकाड तन्मायया विरचितात्मनि सानुपन्ते तत्त्वञ्जसा निगदितं भवता यथाहं संसादयामि भगवन् अनुसादि वृत्त्यं सत्यसिद्धे स्वतृषा आत्मनो अन्यम भक्तारमेश विपदेष्वपि नानुचक्षे सर्वे विमोहितधियस्तव मायये मे ब्रह्मादयस्तनुभृदो बहिरत्तभावाः तस्मात् भवन्तम् अनवद्यम् अनन्तपारम सर्वज्ञम् ईश्वरम् अगुण्ड विगुण्ड दिष्ण्यम् निर्विण्णधीरहमु वृचिनाभिदु तप्तो नारायणं नरसकं शरणं प्रपद्ये श्रीभगवानुवाच प्रायेण बलजालोके योगतत्त्वविचक्षणः समुत्तरन्तु ह्यात्मानम् आत्मनैव अशुभाशयात् आत्मनं गुरुरात्मैव पुरुषस्य विशेषतः यत् प्रत्यक्ष अनुभवानाप्यां शयो असु अनुविद्यते पुरुषस्य मां धीरः साङ्ख्ययोग विशारदः आविस्तारं प्रपश्यन्ति सर्वशक्त्युपब्रह्मितम् एकत्रि चतुष्पादो बहुपादस्तदापतः बह्व्यः सन्ति पुरस्तासुष्टास्तासं मे पौरुषी प्रिया आत्रममार्गयन्त्यर्थः मुयुक्त एतभिरीश्वरं गृह्यमाणिर्गुणैर्लिङ्गैर् आख्याख्यमनुमानतः अत्राप्युदाहरन्ति मिमम् इतिहासं पुरातनम् अवधूतस्य संवादं यदोरमिततेजसः अवधूतं चचं कश्चित् चलन्तम् अवधोपयं कविं निरीक्ष्य तरुणं यदुः पप्रच्छ धर्मवित् यदुर्वाच कुतो पुत्तरियं ब्रह्मन् अकर्तुः स विशारदाः यामासात्यम् अवां लोकं यत्त्वं चरते बालवत् प्रायो धर्मत्व कामेश विभित्सायं च मानवः हेदनैव समीहन्ते आयुष यशस्वियः त्वं तु कल्पः सवि कविदक्ष सबग अमृतभाषणः न कर्ता न खसे किञ्चित् जडन्मत्त पिशाचवत् जनेषु दह्यमानश कामलोपदवाक्निना न दप्यसे अक्षिणा मुक्ता गङ्गाम्बस्त इवत्विभः तम्नः पृच्छतां ब्रह्मन् आत्मनि आनन्तकरणं ब्रूहि स्पर्शविहीनस्य भवतः केवलात्मनः श्रीभगवानुवाच यदनैव महाबाहो ब्रह्मण्येन सुमेधसा पृष्ठसपाजितप्राह प्रश्रयावणनं त्यजः ब्राह्मणोवाच सन्ति मे गुरवो राजन् बहवो बुद्ध्युभाषितः यतो बुद्धिमुपादाय मुक्त अडामीह तान् शृणुं पृथिवी वायुराकाशम् आवोः अग्निश्चन्द्रमा रविः प्रबोधः जखर सिद्धो पतङ्को मधुकृतगजः मधुः हरिणो मीडः पिङ्गला कुररो अल्पकः कुमरी शरकृत सर्व ऊर्णाभिः पुरुषुपेशकृत् एते मे कुरवः राजस चतुर्विंशतिराश्रिताः शिक्षावृत्तिभिर्येतेषाम् अन्वशिक्षम् इहात्मनः यदो यत् अनुशिक्षामि यदा वा नाहुषात्मज तदा पुरुषव्याकरणनिबोध कथयामि ते बोधिराक्रम्यमाणो अभिधीरोः दैववशानुकैः तद्विद्वन्न चलेन् मार्गात् अन्वशिक्षमश्रितैर्कृतं सत्त्वपरात्तसंसर्पेः परात्तैकान्तसम्भवः साधु शिक्षेत भूपृत्तो नखशिष्य परात्पदां प्राणवृत्त्यैव सन्दृश्यन् मुनिर्नैवेन्द्रियप्रियैः ज्ञानं यदा न नश्येत नाविगिर्येत वाङ्मनः विषयेष्व अविशत् योगे नानाधर्मेषु सर्वतः गुणदोषव्यवेदात्मा न विसज्जेत वायुवत् वात्वेष्विकदेहेषु प्रविष्टस्तत् गुणाशयः गुणेन युज्यते योगे गन्धर्वायुर्वात्मदृक् अन्तर्हितश्च स्थिरजङ्गमेषु ब्रह्मात्मभावेन समन्वयेन व्यप्त्याव्यवच्छेत् असङ्गमात्मनो
मुनिर्नवस्त्वं विरतस्य भावयेत् व्याप्त्य व्याप्त्या व्याप्त्या व्यवच्छेदं व्याप्त्या व्यवच्छेदं असंगमात्मनो मुनिर्नवस्त्वं विरतस्य भावयेत् तेजो अवन्नमयित् वायुनिर्देः न स्पृश्यते नवस्तत्तत् कालसृष्टिर्गुणैः स्मृवान् स च प्रकृतितः सिक्तो माधुर्यस्तित्वपूर्णवान् मूर्धृणां मुनिगुणात्यवां मित्रमीक्षोपस्पर्श कीर्तनैः तेजस्य तपसा दीप्तः दुर्दशोदरभाजनः सर्वपक्षाभियुक्तात्मा नागत्यः मलमग्निवत् क्वचित् छिन्न क्वचित् सस्पष्ट अवास्य इच्छताम भक्तिः सर्वत्र तृणं दहन् प्राकुत्तराशुभम् स्वमाया सृष्टमिदं सदसल्लक्षणं विभुः प्रविष्टयेदे तत्तत् स्वरूप अग्निरिवैदसि विसर्गाद्यः श्मशानन्त भावोदेहस्य नात्मनः कालानामिव चन्द्रस्य कालिन व्यक्तवर्त्मना कालिन योगवेगेन बोधानां प्रभाप्ययुः नित्यावपि न दृश्यते आत्मन अग्निर्यदार्शिषां गुणैर्गुणानुपादत्तिः यदा कालं विमुञ्चति न देशो युज्यते गोभिर्का इव गोपतिः बुध्यते स्वेन विनेदेन व्यक्तिस्थ इव तत्कृतः लक्ष्यते स्थूलम् अधिपिर् आत्मा चावस्थितो अर्कवत् नादिस्नेहः प्रसङ्गो वा कर्तव्य क्वापि केनचित् कुर्वन् विन्तेन सन्तापं कबोधैव दीनदिः कबोधं कश्चन आरण्यः कृतनीडः मनस्पदो अवध्यः बाध्यजा सात्वमुवासु कदिचित् समाः कबोधः स्नेहगुणिते हृदयो गृहधर्मिणौ दृष्टिं दृष्ट्या अङ्गेन बुद्ध्यां भवन्ततुः सय्यासनाडनस्थाना वार्ताक्रीडा आसनादिकं मिथुने भूय विसप्तौ चेरतुर्बणराजिषु यं यं वाञ्छते सा राजस्तर्पयन्ते अनुकम्पिता तं समयनयत् कामं कृच्छोर्णशेनाप्यजितेन्द्रियः अबोधे प्रथमं कल्पं कृष्णति काल आगतिः अण्डानि सुषुवे नीरे स्वपत्युः सन्निधौ सति देशकाले विचायन्त अचितौ अवयवा हरेः शक्तिविद्युर्विपाव्याभिः कोमलाङ्गधनुर्हः अजा पुपुषधुः प्रेदौ तं बधिः पुत्रवत्सलः शृण्वन्तौ क्वचितं तासां निर्वृतौ गलभाषितैः तासां पदत्रैः सुस्पर्शैः क्वचितिर्मुक्तचेष्टितैः प्रद्युत्कमैरधीनानां यद्रवः मुदमापदुः स्नेहानुबद्धहृदयौ अन्यन्यं विष्णुमायः विमोहितौ दीनदियो सुषन् पुपुषधुः प्रजाः एकदा चक्मुदस्तासां अन्नर्थं तौ कुडिम्बिनौ परितकानने तस्मिन् अर्थिनौ चेरदुश्चिरं तस्मः तां लुप्तकः कश्चित् यदृच्छादो वनेचरः जगृहे जालमादत्यः चरदः स्वालयान्तिके कबोदिच्छः प्रजापोष सदोत्सुकौ पदोपोषणमादायः स्वनीलम् उपजग्मधः कबोधिः स्वात्मजानवीक्षः बालगञ्जालसम्प्रदान् तान् अप्यतावत् पोषन्ति कुरसदः पृषदुःखिता सासकृत् स्नेहकुलितः दीनचित्ता च मायया स्वयं चावत्यत शिष्य भक्तान् पश्यन्त्यपस्मृतिः अवदच्छात्मजान् भक्तान् आत्मनो अप्यधिकान् प्रियान् भार्यां चात्मसमां तेन उललाभादिदुःखितः अहो मे पश्यता वायम् अल्पपुण्यस्य दुर्मतेः अतृप्तस्य अकृतार्थस्य गृहस्त्रैवर्गिको हरः अनुरूपानुकूला च यस्य मे पतिते वदा शून्यगृहे मां सन्त्यज्य पुत्रैः स्पर्ध्यादि साधुभिः स अहं शून्यगृहे तेन मृततारो मृतप्रजः निजे विषये किमर्थं वः वितुरो दुःखजीवितः तां सदैव आवृतान् जिग्भिर्वृत्तिग्रस्तान् विचेष्टतः स्वयं च कर्मणा शिक्षकः पश्यन्नाप्याबुधो आवदत् तं लप्तः क्रूरः कबोधं गृहमेदिनं कबोधखान् कबोधिं च सिद्धार्थः प्रयोगृहम् एवं कुटुम्ब्य शान्तात्मः सुन्तरामः पतत्रिवत् पुष्णकुटुम्बं विकृपणः सानुपन्त अवसीदति यः प्राप्य मानुषं लोकं मुक्तिद्वारम् अभावृतं कृष्णसुखवत् सक्तस्तमारूढच्छिदं विबुधुः श्री हरे नमः शरणं गोपिका गोविन्द गोविन्द
अदाष्टमध्यायः ब्राह्मणोवाच सुखमैन्द्रिकं राजन स्वर्गे नरके एव च देहिनं यत् यथा दुःखं तस्मात् नैच्छेद तद्बुधः प्रासं सुभ्रष्टं विरसम महान्तम स्तोकमेव वा यदृच्छयैव उपदितं यदृच्छयैव आपदितं ग्रसेत् आजगरो अक्रियः सहिदा हानि पूर्णः निराहार अनुपक्रमः यदि नोपनमेत् प्रासो महाहिरिव दृष्टमुक् ओजसः बलयुतं विप्रत देहम् अकर्मकं स्वयं वेदनत्रश्च नेहतेन्द्रियवानपि मुनिः प्रसन्नं गम्भीरः दुर्विकाख्यो दुरत्ययः अनन्तबालः अक्षेप्यः स्तिमिदोदः इमानवः समृद्धकामो हि न वा नारायण परो मुनिः न सर्पेद न शुष्येत सरिद्भिरिव सागरः दृष्ट्वा स्त्रियं देवमयं तद्भावेत् अजितेन्द्रियः प्रलोभितः पतत्यन्ते तमस्यक्नौ पतङ्गवत् हिरण्यवर्णाम्बरादे रव्येषु मायारसिदेषु मूढः प्रलोभितात्मा शिवभोगबुद्ध्यां पतङ्गवन्नश्यति नष्टदृष्टिः स्तोकं ग्रसेत्प्रासं देहो वर्तेतु यावतः ग्रहाण अहिंसन् आदिष्टेत् नृत्यं मादकरिं मुनिः अणुप्यश्च महत्यश्च शास्त्रेभ्यः कुशलो नरः सर्वदा सारमादत्यात् पुष्पेभ्यैव षट्पथः सायन्तनं स्वस्तनं वान संरक्षणीदमुपेक्षितं पाणिपात्रोदरामत्रो भक्षिकेवन्न संकृहि सायन्तनं स्वस्तनं वान संरक्षणीदभिक्षुकः भक्षिका इव संरक्षणेन सहतेन विनश्यति पदापि युवतीं भिक्षुर्न सुषेत् दारवीम् अपि सुषन् खरीव पत्यदः करिण्यः अङ्गसङ्गतः आदिकच्छत् स्त्रियं प्राज्ञ कार्किचन् मृत्युमात्मनः वलादिघैः स हन्यतः खजर अन्यर्गजो यथा नैदेयं नोपवाक्यं च डोक्तर्यत्र दुःखसञ्चितं पुङ्क्ते तदव्यथाचान्यो मधुहेवार्थ विन्मधु सुदुःखोपार्जते वेतर आशासानाम विहासशः मधुहेवाकृतो पुङ्क्ते यदिर्वै प्रथमेदिनां राम्यगीतं न शृणुयात् यदिर्वणचरं क्वचित् चक्षद हरिणात् पत्तन मृगयोर्गीतमोहितात् रज्यवादेत्र गीतन् जषन् ग्राम्याणि योषिताम् आसंक्रीड नखो पश्यः ऋष्यशृङ्गो गृहीसुतः चक्वयादि प्रमादिन्या जनो रसविमोहितः मृत्युमृच्छत्यसद्बुद्धिर्मीनस्तु बडिशर्यदा इन्द्रियाण जयन्त्याशु निराहार मनीषिणः वर्जयित्वा रसनं तन्निरन्नस्य वर्तते तावज्जितेन्द्रियो न स्यात् विजितान्येन्द्रिय पुमान् न चेत् रसनं यावज्जितं सर्वं जिते रसे पिङ्गलानाम वेश्य आसीत् विदेहनगरे पुरः तस्यामे शिक्षितं किञ्चिन्निबोध नृपणन्तन सा स्वैरिण्येकदा कान्तं सङ्गेदः उपनिष्यति अवुत्काले बहिर्द्वारे विप्रतिरूपमुत्तमं मार्गे आगच्छतो भिक्षपुरुषान् पुरुषशव तान् शुल्कदान् वित्तवतः कान्तान् मेने अर्थकामुका आगदेषु अभयादेषु सा सङ्केतोपजीविनी आप्यन्यो वित्तवान् को अभिः मामुपैष्यति स्फूरितः एवं दुराशया त्वस्तनेत्र त्वार्यवलम्बति निर्गच्छन्ते प्रविशति निषेधम समवत्यत तस्या वित्ताशया सुष्यते वक्त्राया दीनचेतसः निर्वेद परमो जग्ने चिन्ता हेतु सुगावहग तस्यः निर्विण्ण चित्ताया गीतं शृणु यदा मम निर्वेद आशापाषाणम पुरुषस्य यदा ह्यसिः न ह्यङ्गजात निर्वेदो देहबन्तं जिहासति यदा विज्ञानरहितः मनुजः ममदां नृप पिङ्गुलवाच अहो मे मोहविदितिं पश्यता विजितात्मनः या कान्तासतः कामं कामय्येन बालिशा सन्तं समीपे रमणं यदि प्रदं वित्तप्रदं नित्यमिमं विहाय आगामदं दुःखभयादि शोकं मोहप्रदं दुश्चमहं भजे अज्ञा अहो मया आत्मफलितापितो वृतः साङ्केत्यवृत्त्यादि विकर्ह्य वार्तया स्त्रैणान् नरात् यातदृशो अणुशोच्यात् क्रीडेन वित्तं यदिमात्मनेच्छति यदस्तिभिर्निर्मितवंशवंस्य स्तूणमस्तु त्वचा रोमनखैः पुनत्तमं सुरन्नवत्वारम् आहारमेदत्
यन्मत्र पूर्णं मधुपैति खान्या खान्या विदेहानां पुरेह्यस्मिन् अहम् एकैव मूढधिः यान्यमिच्छन्त्यसत्यस्मात् आत्मदात् काममच्युतात् सुहृत्पृष्ठतमो नाथः आत्मचायं शरीरम तं विक्रिया आत्मनैवाहम रमे अनेन यथा रमा क्रियत प्रियन्ते व्यभजन् कामा यः कामदा नरः आत्यन्तवन्तो बाध्यः देवा वा कालवितृताः नूनमेह भगवान् प्रीतः विष्णुः केनापि कर्मणा निर्वेदो अयं दुराशाय यन्मे जातः सुभावः मयमसूर मन्दभाग्यायः संश्लेष निर्वेद हेतवः ये येनाणपन्तं निष्कृत्य पुरुषः सममृच्छति तेनोपकृतम् आदायः सरसा राम्य संकटः त्यक्त्वा दुराशा शरणं व्रजामि तम् अधीश्वरम् सान्दुष्ट शततत्येतत् यदा यदा लाभेन जीवति विहाराम्यमुनैवाहम् आत्मनः रमणेन वै संसारकोपे फलितं विषये वशितक्षणं ग्रस्तं कालाहिना आत्मनं क्व अन्यस्त्रादुम् अधीश्वरः आत्मवशात्मनो गुप्ता निर्वृत्तेद यदा किलात् अप्रमत्त इदं पश्यतु ग्रस्तं कालाहिना जगत् ब्राह्मणवाच एवं व्यवसितमदे दुराशां कान्तदर्शजां चित्वा समम् आस्थाय संयम उपविवेश सः आशहि परमं दुःखं नैराश्यं परमं सुखं यदा सञ्चित्य कान्ताशां सुखं सुष्पाप पिङ्गला आशहि परमं दुःखं नैराश्यं परमं सुखं यदा सञ्चित्य कान्ताशां सुखं सुष्पाप पिङ्गला श्रीमद्भागवते महाभारते संहितायाम् एकादशस्कन्धे अष्टमाध्यायः श्री हरे नमः शर्मः गोविन्द गोविन्द जय जानकी जय राम राम जय राम राम अदनवमोऽध्यायः ब्राह्मणवाच परिगृह्य हि दुःखाय यत् प्रियतमं नृणाम अनन्तं सुखमाप्नोति तत्त्वान् यस्तकिञ्चनः सामिषं करुणं जग्नोन् परिणो ये निरामिषः तदामिषं परित्यज्य स सुखं समविन्दत न मे मानावमानस्तो न चिन्तः गेहपुत्रिणाम् आत्मक्रीडा आत्मरतिर्विचरामेघपालवत् त्वापिव चिन्तया मुक्तो परमानन्त आप्लुतो यो विभक्तो जडो बालो यो गुणेभ्यः परं गतः क्वचित् कुमारे त्वात्मानं गृणानान् गृहमागतान् स्वयं दानार्हयामास क्वापि आदिषु बन्धुषु देशम् अप्यवहारार्थं सालिन् रहसि पार्थिवः अपक्नन्त्या प्रकोष्ठस्थाश्चक्रुः शङ्गास्पणं महत् सादज्जुगुप्सितमत्वा महति वेडिता ततः पवञ्चैककषः सङ्गान् तौ पाण्ड्योरशेषयत् कवैरप्यवत् घोषो ह्यवक्नन्त्या स्मशङ्कयोः तत्राप्येकं निर्विदत् एकस्मान्न अभवत् तणिः अन्वशिक्षमेमं तस्यः उपदेशमरिन्दम लोकान् अनुचरन् यदान् लोकतत्त्वविवत्सया वासे बहुनं कलहो भवेत् वार्ता तयोरभिः एक एव चरेत् तस्मात् कुमार्या इव कङ्कणः मणि एकत्र संयोज्यात् जितश्वासो जितासनः वैराग्याभ्यासयोगिनः त्रियमाणम् अदन्त्रितः यस्मिन् मनोलप्तपदं यदेतश्चनैः सनिर्मुञ्चति कर्मरेणुन् सत्त्वेन वृत्तेन रजस्तमश्च विधूय निर्वाणमुपैत्यनिन्तनम् तदेव आत्मन्य अवरुत्तचित्तो न वेद किञ्चित् बहिरन्तरं वा यदोषकारो नृपतिमर्वचन्तमिषौ गतात्मन तदर्श पार्श्वे एकचार्यनिकेतः स्यात् अप्रमत्तो गुहाशयः अलक्ष्यमाणः आचार्यर्मुनिरेह अल्पभाषणः गृहारम्भो अतिदुःखायः विपुलश्चात्रवात्मनः सर्वं परकृतं व्यस्मः प्रविश्यः सुखमेधते एको नारायणदेवः पूर्वसृष्टं स्वमायया संहृत्य कालकलयः कल्पान्त इदमीश्वरः एक एवाद्वितीयो अबुदात्मा आधारो अखिलाशयः कालेन आत्मानुभावेनः साम्यं निदासो विभक्तिषु सत्त्वादिषु आदिपुरुषः प्रधानपुरुषेश्वरः परावरणं परम अस्ते कैवल्यसंज्ञितः केवल अनुभव आनंद संदोहो निरुपाधिकः केवल आत्मानुभावेनः स्वमायां त्रिगुणात्मिकां संक्षोभयन् सुजत्यादो तयः सूत्रमदिन्दम तामह स्त्रीगुणव्यक्तिं
सुजन्त्यम विश्वतमुखम यस्मिन् प्रबोधमिदम विश्वं येन संसरते पुमान् यदो नाभिहृदया वर्णम सन्दत्य भक्ततः तया विहृत्य भूयस्तां रसत्येव महेश्वरः यत्र यत्र मनोदेहि धारयत् सकलं दिया स्नेहात् त्वषत् भयात् भाभिः आदि तत्तत् स्वरूपतां कीटप्रसंस्कृतं ध्यायन् कुट्यं तेन प्रवेशितः यादि तत्सात्मतां राजन् पूर्वरूपम् आसन्त्यजन् एवं गुरुप्त्यजेदेप्यजेषा महे शिक्षिता मदिः सात्मोपशिक्षिताम् उम्बत्यं शृणुमे वदतु प्रभो देहो गुरुर्ममः विरक्ति विवेक हेतु विप्रतस्मात् सत्त्वनिधनं सददात्युतर्कं तत्त्वान्यनेन विमृशामि यथा तथाधिः पारक्यमित्यवसितो विचरां असङ्गः जायात्मजात्मं पशुप्रत्य गृहाप्तवर्गान् पुष्णादि यत्प्रियत् चिकीर्षुयतया विदन्वन् स्वान्ते सकृत समवरुत्त तनस्सदेह सुष्मास्य बीजम् अवसीदति वृक्षधर्मा जिह्वैकतो अमुम् अवकर्षति कर्हि दर्शां शश्नो अन्यतस्तकुतरं श्रवणं कुतश्चित् प्राणो अन्यतश्च चवडतृक् क्वच कर्मशक्तिर्बह्व्यः सपत्न्यैव गेहपदिं लुनन्ति सृष्टा पुराणि विविधान् अजया आत्मशक्त्या वृक्षान् सरीसृपपशून् अगतं स मत्स्यान् तैस्तर अदुष्टहृदयः पुरुषं विदायः ब्रह्मावलोकदर्शनं मदमापदेवः लब्धा सुदुर्लभमिदं बहुसम्भवान्ते मानुष्यम् अर्थ तमनित्यमभिह धीरः दुर्नं यदेतन्न पदेत् अनुमृत्य यावत् निस्सय साय विषयः खलु सर्वदा स्यात् एवं संजात वैराग्यो विज्ञानालोक आत्मनिः विचरामि महिमेदं मुक्तसङ्गो अनहङ्कृतिः न ह्यकस्मात् कुलज्ञानं सुस्थिरं स्यात् सुपुष्कलं ब्रह्मैतत्तद्वितीयं बहिः गीयते बहुदर्शिभिः श्रीभगवानुवाच इत्युक्तस्य यदुम विप्रस्तमामन्त्र्य गभिरधिः पन्थित अप्यतितो राज्ञा यो गिर्विप्रहो यथा कथम अवधूत वचश्रुत्वा पूर्वशर्णः स पूर्वजः सर्वसङ्गविनिर्मुक्तः समचित्तो बभूवः श्री हरिनिवासं श्रीमः गोविन्द गोविन्द अथ दशमोऽध्यायः श्रीभगवानुवाच मयोदिदेष्वावहितः स्वधर्मेषु मदाशयः वर्णाश्रमकुलाचारम् अहमात्मा समाचरेत् अन्विक्षेद विशुद्धात्मा देहिनां विषयात्मनां पुनश्तत्त्वध्यानिनः सर्वारम्भ विपर्जयम् सुप्तस्य विषयालोहो जायद वा मनोरथः नानात्मकत्वात् विपुलस्ततः पेदात्मविधिर्गुणैः निवृत्तं कर्मस्वे सेवेद प्रवृत्तं मत्परस्ति चेत् जिज्ञासायां संप्रवृत्तः नात्रियत् कर्मचोदनाम यमान् अवीक्ष्णं सेवेद नियमान् मत्परः क्वचित् मदभिज्ञां गुरुं शान्तम् उपासीत मदात्मकम् अमान्यमत्सरो दक्षो निर्ममो दृढसंस्कृतः असत्वरो अत्यजिज्ञासुर् अनसूयुर् अमोघवाक् जायापत्य गृहक्षेत्र स्वजन द्रविणादिशो उदासीन समं पश्यन् सर्वेषु आत्मविभात्मनः विलक्षणः स्थूलतो सूक्ष्मात् देहात् आत्मेक्षिता सुदृक् यदाग्निदारुणो दाह्यात् दाहुको अन्यः प्रकाशकः निरतोपत्यानुबृहन्नाणात्मं तत्कृतानुगुणान् अन्धप्रविष्ट आदत्त एवं देह गुणान् परः यो असौ गुणैर्विरचितो देहो अयं पुरुषस्य हि संसारस्तन्निबन्तो अयं पुंसो विद्याच्चिदात्मनः तस्मात् जिज्ञासया आत्मानम् आत्मस्थं केवलं परमं साङ्गम्यः निरसेदेतत् वस्तुबुद्धिं यदा क्रमम् आचार्य अरणिरात्या स्यादन्ते उत्तरारणिः तत्सन्धानं प्रवचनं स्यादन्ते वास्युत्तरारणिः तत्सन्धानं प्रवचनं विद्यासन्ति सुगावः वैसरदि साधि विशुद्धबुद्धि दुनादिमाया गुणसम्प्रसूतां गुणां च सन्दह्य यदात्ममेदत् स्वयं च साम्यत्यसमित् यदाग्निः आदेशं कर्मकर्तॄणां भक्तानां सुखदुःखयोः नानात्वमदनित्यत्वं लोककालागतात्मनां मन्यसे सर्वभावानां संस्था ह्यौत्पत्तिः यदा तदा कृतिभेदेन जायते भिद्यते चदिः एवम् अप्यङ्ग सर्वेषां देहिनां देहयोगतः काल अवयवतः सन्ति भावः जन्मादयो असकृत् अत्रापि कर्मणं कर्तुम् अस्वातन्त्र्यं च लक्ष्यते
भक्त सुख दुःखयोः कौन्वर्तो एव संभजत् न देहिनां सुखं किञ्चित् विद्यते विदुषामपि तथा च दुःखं मूढनम तदा अहंकरणं परम यदि प्राप्तं विकातं च जानन्ति सुख दुःखयोः ये अभ्यता न विदुर्योगं मृत्युर्न प्रभवेत् यदा कौन्वर्तो सुखयत्यैनं कामः मृत्युरन्तिके आघातं नियमानस्य वत्यस्यैव न दुष्टितः सुजं च दृष्टवत् वृष्टं स्पर्तासो ययव्ययैः सुतं च दृष्टवत् दृष्टं स्पर्ता सूयाययव्ययैः बह्वन्तराय कामत्वात् कृषिवच्चापि निष्फलम् अंतराय अभिहतो यदि धर्म स्वनुष्ठितः देनाभिः निर्जितं स्थानं यतः गच्छति तच्छृणु यस्पृह देवता यक्तिः स्वलोकं यादि याक्तिकः वञ्चित देववत्तत्र भगवान् दिव्यान् द्विजाच्छिदान् स्वपुण्यो वचिते सुप्रह विमानः उपगीयते गन्धर्वैर्विहरणमध्ये देवीनां श्रुत्यवेशदृक् श्रीभिः कामगयानेन किङ्गिनी श्रीभिः कामगयानेन किङ्गिनी जालमालिना क्रीडन्नः वेदात्मपादमसुरागिरीषु निर्वृतः तावत् प्रमोदते स्वर्गे यावत् पुण्यं समाप्यते क्षीणपुण्यः पदत्यत्वाक् अनिच्छन् कालचालितः यत्यधर्मरत संगाद असतां वाजितेन्द्रियः कामात्मा कृपणः लुप्तः स्थैनो बोधविहिंसकः वसून् अभिदिना आलप्यः प्रेतबोधकणान् प्रयजन् नरकान् अपसः जन्तुर्गत्वः यात्युल्पणं तमः कर्माणि दुःखोदर्काणि कुर्वन् देहेन दैः पुनः देहमाभजते तत्र किं सुखं मत्यधर्मिणः लोकानां लोकपाणानां मद्भयं कल्पजीविनां ब्रह्मण अभिभयं दत्तः त्रिपरात्तपरायुषः गुणाः सृजन्ति कर्मणि गुणो अनुसृजते गुणान् जीवस्तु गुणसंयुक्तो भुङ्क्ते कर्मफलाञ्जसो यावत् स्यात् गुणवैषम्यं तामन्नानात्ममात्मनः नानात्ममात्मनो यावत् पारतन्त्र्यं तदैव हि यावदस्यास्पतन्त्रत्वं तावदेश्वरतो भयम् एतत् उपासीरंस्ते मुह्यन्ते सुचार्पितः कालात्मात्मागमो लोकस्वभावो धर्म एव च इति मम बहुधा बहुर्गुणव्यधिकरे रति तत्त्ववाच गुणेषु वर्तमानोभिः देहचेष्प अणुभावृतः गुणेर्न बध्यते देहि बध्यते वा कथं विभो कथं बध्यते विहरेत् गैर्वः ज्ञायेद लक्षणैः किं वञ्चितोद पृच्छेत् सहितासीद यादि वा एतदच्युत मे ब्रूहि प्रश्नं प्रश्नविदाम्बर नित्यमुक्तो नित्यपत्त एक एवेदि मे भ्रमः श्री हरे नमः शरण श्रीमः गोपिकाज गोविंद गोविंद switch सही श्री हरे नमः शरण श्रीमः गोपिकाज गोविंद गोविंद கரெக்டாக தான் படிச்சிருக்கேன் நான் சரியா தெரியல ஓகே அதே ஏகாதಶ அத்தியாயம் 11வது அத்தியாயம் श्री भगवाच भक्त मुक्ति दीक्षा व्याख्या गुणधर्मेण वस्तुतः गुणस्य माया मूलत्वान्नद्मे मोक्षणबन्धनम सोगमः सुखं दुःखं देहोपत्तिश्च माया स्वप्न यदा आत्मनः क्यादिः संशोधन वास्तवे विद्या विद्ये मम धनः विद्युत्तव शरीरनमः
मोक्षबन्धकरिः अत्यै मायया मे विनिर्मितः एकस्यैव ममांसस्य जीवस्यैव महामदे पन्तो अस्य अविद्यया अनादिर्विद्यया च तथेतरः अधपत्तस्य मुक्तस्य वैलक्षण्यं वदामि देहे विरुद्धधर्मिणोस्ताद स्थितयोरेकधर्मिणे सुवर्णवेदसदृशौ सखायो यदर्च्येदु तदनीडच्च वक्षः एकस्तयो पादति पिप्पलान्नमन्यो निरन्नाभि बलेन भूयान् आत्मनमन्यं च सद्दिवेदकृत्वान् अभिप्पलादो नदु पिप्पलादः यो अविद्यया यः सदुः नित्यपत्तः विद्यामयो यः सदु नित्यमुक्तः देहस्ताभिन देहस्थो वेत्तान स्वप्नात् यदोत्थितः अदेहस्ताभिदेहस्थः कुमुदिः स्वप्नदृक् यदा इन्द्रियार्थेषु गुणैरविगुणेषु च गृह्यमाणेषु अहं कुर्यान्न यत्त्वान् यस्ताभिक्रियः दैवादीने शरीरस्मिन् गुणभाव्येन कर्मणः वर्तमानः भूतस्तत्र कर्तास्मीति निपत्यते एवं विरक्तशयनः आसनाडन मज्जने दर्शन स्पर्शन प्राण भोजन श्रवणादिषु न तदा पत्यते तत्रादयन् गुणान् प्रकृतिस्थ अप्यसंसक्त यदा कं सविधानिलः वैसारत्यक्षया संगसितया चिन्न संशयः प्रतिपत्त इव स्वप्नान् प्राणत्वात् विनिवर्तते यस्य वेदसङ्कल्पः प्राणेन्द्रिय मनोदीयाम तत् यस्य विनिर्मुक्तः देहस्ताभिः तद्गुणैः यस्यात्मा हिंस्यते हिंस्रैर्येन किञ्चित् यदृच्छः अच्यते वा क्वचित् तत्र न व्यतिक्रियते बुधः न स्तवेद न भिन्यन्ते कुर्वतः सात्वसाधु वा वदतः गुणदोषाप्यं वर्जितः समत्रमुनिः न कुर्यन्न वदेत् किञ्चिन्नाप्यायत् सात्वसाधु वा आत्मरामाणया वृत्त्यः निसृत जडवन्मुनिः शब्दब्रह्मणि निष्णातः न निष्णायात् फले यदि समस्तस्य समफलः ह्यदेनुमिव रक्षतः कां दुःखदोहाम् असतिं च बाल्यां देहं पराधीनम् असत्प्रजां च वृत्तन्तु अदित्यकृतमङ्ग वाचं हीना मयः रक्षति दुःखदुःखी यस्यां न मे पावनमङ्गकर्मः स्थितत्वप प्राणनिरोधमस्य लीलावतेरेप्सितं जन्म सुतद्भव प्राणनिरोधमस्य लीलावतेरेप्सितं जन्म वा स्यात् पन्थं किलं तम विप्रियन्न धीरः एवं जिज्ञासया बोह्य प्राणत्वप्रममात्मनि अवारमेदविरजमनः मय्यर्प्य सर्वगे यत्यनीशो धारयितं मनोः ब्रह्मणि निश्चलं मयि सर्वाणि कर्माणि निरपेक्ष समाचर सत्तालुन्मे कदा शृण्वन् सुभद्रः लोकपावनीः गायन् अनुस्मरन् कर्मः जन्म चापि नयन् मुहुः मदत्य धर्मकामार्थनाचरन् मदाभाषयः लभते निश्चलं भक्तिं मय्युत्तम सनातने सत्सङ्गलब्धया भक्त्यः महिमांस उवासिता सवै मे दर्शितं सद्भिर् असञ्जसा विन्तते पदम् उद्वाच साधुस्तवोत्तमश्लोक मदकीर्तृक्विदक् प्रभो भक्तिस्तयुपयुज्यते कीदृशे सद्भिरातृता हे धर्मपुरुषाध्यक्ष लोकाध्यक्ष जगत्प्रभोः प्रणदाय अनुरक्ताय प्रवन्नाय च कथ्यतम त्वं ब्रह्म परमं व्योमः पुरुष प्रकृते परः अवधिन असि भगवन् स्वेच्छोपात्त पृथक् प्रभुः श्रीभवण च कृपालुरखुद्रोहस्तिदिक्षुः सर्वदेहिनां सत्यसार अणवत्यात्मः समः सर्वोपकारकः कामर आहतदान्तो मृदुः सुचिर अकिञ्चनः अनिहो बुधमुखभ्रान्तः शिस्त्रो मच्चरणो मुनिः अपरमत्तो गभीरात्मा तुतिमान् जितं षड्गुणाः अमानिमानत कल्पः कल्पमैत्रकारुणिक कविः आज्ञा एवं गुणान् दोषान् मयः आदिष्टानपि स्वगान् धर्मं सन्त्यज्य यः सर्वान् मां त्यजेत सत्तम ज्ञात्वा अज्ञात्वाद ये वै मां यावन् व्यश्चास्मि यादृशः भजन्ति अनन्यभावेन देवः भक्ततमा मद मल्लिङ्गमद्भक्त जनदर्शन स्पर्शनार्चनं परिसर्जा सुधिः प्रक्व गुणकर्मानुकीर्तनम् मत्कथा श्रवणे शतः मदनित्यानमुत्तम सर्वलाभोपहरणं दास्येन आत्मनि निवेदनं मज्जन्म कर्म प्रखादनं मम पर्वानुमोदनं गीतताण्डववादित्र गोष्ठीभिर्मद्गृहोत्सवः यात्रां
बलि विधानं च सर्ववार्षिक पर्वसु वैदिक तांत्रिके दीक्षः मदीय व्रतधारणम मम चस्तावने सत्तास्पदः संहत्य चोद्यमः उद्यान भवना क्रीडन् पुरमन्दिर कर्मणि सम्मार्जनो उपलेवाप्यां सेगमण्डलवर्तनेः महशुश्रूषणमख्यं दासवत् यद् अमायया अमानित्वम् अदम्बित्वं तदस्य अपरिकीर्तनं अभी दीपावलोकं में निवेदितं यत् यदिष्टतमं लोके यच्चादिप्रियमात्मनः तत्र निवेदयन् मह्यम् तदानन्त्याय कल्पते सूर्यः अग्निर्ब्राह्मणो गावो वैष्णवकं मरुज्जलम् मूरात्मा सर्वबोधः पत्र भोजापदानि मे सूर्य विद्यः त्रयः अभिशक्नो यचेदमाम आदित्येन तु विप्राक्रिये पुष्पङ्गः व्यवसादिना वैष्णवे बन्धु सत्कृत्यः हृदिके ध्याननिष्ठयः वायो मुख्यधिया स्तोयः द्रव्यस्तोयं पुरस्कृतिः स्थाननिलय मन्त्रहृदये वगर् आत्मानमात्मनिः क्षेत्रं सर्वबोधेश समत्वेन यजते मां दिष्ण्येषु वेशविधि दिष्ण्येष्वेष्विधि मद्ध्रुवं संगचक्र गदाम्बुजः युक्तं चतुर्भुजं शान्तं ध्यायन् अच्छेत् समाहितः इष्टापूर्तेन मां यजेत समाहितः लभेद मयि न सद्भक्तिं मत्स्मृतिः साधु सेवया आयन भक्तियोगेन सत्सङ्गेन विनोत्तव न वायो विद्यते सुत्रिङ्गे प्रायणं हि सदामहम् आदितत्व परमं गुह्यं शृण्वदो यदनन्तन सुगोप्यमपि वक्ष्यामि त्वं मे वृत्तिः सुहृत् सगा श्री हरे नमः शर्म गोविंद गोविंद आदत्वाद सद्यः श्री भगवानुवाच न रोदयति मां योगो न सांख्यं धर्म एव च न स्वाध्यायस्तपस्त्यागो न नेष्टापूर्तं न दक्षिणा वृतानि यज्ञसन्तांसि तीर्थानि नियमायमाः यदा वरुन्ते सत्सङ्गः सर्वसङ्गापहो हि मां सत्सङ्गेन हितैतय यादुतानां मृगा खगाः गान्धर्व अप्सरसो नागः तीर्थचारणगुह्यकाः विद्याधरः मनुष्येषु वैश्यसूत्रस्त्रियो अन्त्यजाः अजस्तम प्रकृतयस्तस्मिन् युगे अनगे बहवो मत्पदं प्राप्तस्ताष्टकायादवातयः कृष्णपर्व बलिर्बाणः मयश्चाद विवेशनः सुग्रीव हनुमान् वृक्षो गजो कृत्वा बलिपदः यादगुप्च वृजगोप्यः यज्ञपत्न्यस्तदा परे दे नादित श्रुतिगण नोपासित महत्तम अवरदादप्त तपसः सत्सङ्गान् मामुपागतः केवलेन हि भावेन गोप्यः भावो नकामृगः यन्यमूढधिया हृदयनगः सिद्धः मामियुरञ्जसा यं न योगेन साङ्ख्यरः दानव्रत तपो आत्तरिः व्याख्यास्वाध्याय संन्यासः प्राप्नुयात् यत्नवानपि रामेण सत्यं मधुराम प्रणीतम् स्वाबल्किन मयि अनुरक्तचित्तः विगाढभावेन नमः वियोग तीव्रादयो अन्यन्तु सखा सुखाय आस्ताक्षभा पृष्ठतमेन विदितः मयैव वृन्दावनगोचरेण क्षणात्तवत्ता प्रणरङ्गदासम हीना मयः कल्पसम बभूवधुः तानाविदन् मयि अनुषङ्गभक्तधियः मनस्तदेदं तदेदं यदा समादो मणिः अप्तितोयः अद्य प्रविष्टा इव नामरूपे मत्कामरमणं जारं मत्स्वरूपविदो अबलाः जारमस्वरूपो मत्कामरमणं जारमस्वरूपविदो अबलाः मत्कामरमणं जारमस्वरूपविदो अबलाः ब्रह्म जारमस्वरूप मत्कामरमणं जारमस्वरूपविदो अबलाः ब्रह्म परमं प्रावः सङ्गच्छतु सदर्शसः तस्मात्त्वम् उत्तमोत्सृज्य चोदनं प्रतिचोदनां प्रवृत्तं च निवृत्तं च स्वतन्त्रं स्वतमेव च मां एकमेव शरणम् आत्मानं सर्वदेहिनां याहि सर्वात्मभावेन मया स्या अहुदोपयः उत्तवाच संशय शृणुतो वाचं तव योगेश्वरेश्वर न निवर्तत आत्मस्थो येन ब्राह्म्यति मे मनः श्री भगवानुवाच स एष
विवर प्रसूति प्राणेन ग्रोषेण गुहां प्रविष्टः मनोमयं सूक्ष्मविवेद्य रूपं मात्रा स्वरूपर्ण इति स्थविष्टः यदा नलके अनिलबन्धरोषिमा बलेनः तारुण्य अधिमत्यमानः अनुप्रचारदो हविषा समित्यते तदैव मे व्यक्तिरियं हि वाणी एवं गतिः कर्म गतिर्विसर्गो घ्राणो रसो तृक्स्पर्श श्रुतिश्च संकल्प विज्ञानम् अदाभिमानः सूत्रम् अज सत्त्वतमो विकारः अयं हि जीवस्त्रीवृत्ति अब्जयोनि अव्यक्त एको वयसा स अत्यः सृष्टशक्तिर्बहुदेव वादी बीजानि योनिम प्रतिपत्य यत्पत् यस्मिन् इदं प्रोतमशेषमुहूर्तं पडो यदा तन्तुविधान संस्थः ये एष संसारतरुः पुराणः कर्मात्मकः पुष्पबले प्रसूते ते अस्य बीजे साधमूलस्त्रीनाळस् पञ्चस्कन्धः पञ्चरस प्रसूतिः असैकशाखो ते सुवर्णनील स्त्री सुवर्णनील स्त्री वल्गलो ते बलो अर्कं प्रविष्टः अदन्ति चैकं फलमस्कं पुत्रा रामेचर एकम् अरण्यवासाः हंस एकम बहुरूपमिज्जैर् मायामयं वेदस वेदभेदम एवं गुरुपासनैक भक्त्या विद्याकुडारेण शिदेन धीरः विवृश्य जीवाशयम् अप्रमत्तः सम्पत्य चात्मानमद तजास्त्रं चात्मानमद तजास्त्रं श्रीमद्भागवते महापुराणे संहितायां एकादशस्कन्धे द्वादशाध्यायः श्री हरिनमः शर्मः गोपिकाजीवनस्मरण गोविंद गोविंद जय जनकांत स्मरण जय जय राम राम இப்போ 13வது அத்தியாயம் அம்சாக்கியானத்தோட பூர்த்தி அடையுது. இன்னைக்கு பாராயணம் 6வது நாள் பாராயணம் பூர்த்தி அடையுது. ராம ராம ராம. श्री भगवानवाच सत्वराजस्तमेधि गुणः वृत्तिर्न चात्मनः सत्वेन आञ्जतमो अन्यत् सत्वं सत्वेन चैव हि सत्त्वात् धर्मः भवेत् वृत्तात् पुंसमद्भक्तिलक्षणः सात्विको वासिका सत्वं ततो धर्म प्रवर्तते धर्मराजस्तमो अन्यत् सत्त्ववृत्ति अनुत्तमः आशुनस्य धर्मोलः ह्यधर्म उपये हदे आगम अपप्रजा देशः कालकर्म च जन्म च ध्यानमन्त्रादः संस्कारः तसेदे गुणहेतवः तत्तत् सात्विकम् एवेषां यत्तत् वृत्तः प्रचक्षते निन्तन्ते तामसं तत्तत् राजसं तत्तुपेक्षितं सात्विकाञ्जेव सेवेद पुमानसत्त्व विवर्तये ततो धर्मस्ततो ज्ञानं यावत् स्मृतिरपोहनं येन संघर्षजो वह्निर् त्यक्त्वा साम्यति तत्फलम् एवं गुणं व्यत्ययजो देह साम्यति तत्क्रियः उत्तुवाच विदन्ति मत्या प्रायेण विषयान् पदमापतां तदपि वञ्चते कृष्ण तत्कथं खगराजवत् तदपि वञ्चते कृष्ण तत् कथं खगराजवत्. श्री भगवानवाच अहमित्यन्यथा बुद्धिः प्रमत्तस्य यदा हृदि उत्सर्पति रचो घोरं ततः वैखारिकं मनः रजोयुक्तस्य मनसः संकल्पः स विकल्पकः अधकामः गुणात्यानतदुत्सहः स्यात्ति दुर्मदेः करोति कामवरसगः कर्माणि अभिजितेन्द्रियः दुःखो दक्कानि संवश्यन् रजो वेगविमोहितः रजस्तमोक्तं यद्भिः विद्वान् विक्षिप्तति पुनः अदन्त्रितो मनोयञ्चन दोषदृष्टिर्न सज्जते अप्रमत्त अनसयादियञ्चेत् मनोमय्यर्पयञ्चनिः अनिर्वृण्णः यथा कालं जितश्वासो जितासनः वेदावन्योः आदिष्टः मच्छिष्यैः शनकादिभिः सर्वदा मन आकृष्य मय्यत्त आवेश्यते यतः. उतुवाच यदा त्वं शनकादिभ्यः येन रूपेण शेषवः योगम् आदिष्ट वाणे दत् रूपमिच्छामि वेदितं. श्री भगवानवाच पुत्र हिरण्यगर्भस्य मानसः शनकादयः पृच्छ पितरं सूक्ष्मं योगस्यैकान्तिकं गतिं शनकादय उचः पुनेश आविशते चेदः गुणश्चेदसि च प्रभुः कथमन्योन्य संत्यागो मुमुक्षुर अदितिदिर्षोः. श्री भगवानवाच एवं पृष्ठ महादेवः स्वयंपुर्बोधभावनः त्यायमाण प्रश्नबीजं नाप्यपद्यत कर्मदिः समाम् अचिन्तयत् देवः प्रश्नपारदितिदिर्षयो अस्याहं हंसरूपेण सखासमगमं तथा प्रश्नमन्त उपवृद्धः कृत्वा पादाभिवन्तनं ब्राह्मणमकृतः कृत्वा प्रपृच्छः को भवानिति यद्यहमनिः पृष्ठस्तत्त्वजिज्ञासु विस्तता यदवोचमहं देभ्यः तदुत्तव निबोधमहे वस्तुनो यत्यनात्मम् आत्मनः प्रश्नयितृषः कथं गणेदव विप्रः वक्तृवा मे क आशयः
पंचात्मकेषु बोधेषु समानेषु च वस्तुतः वो भवानीति प्रश्नो आचारम्भो क्षणत्तकः मनसा वाचसा दृष्टिः गृह्यते अन्य अभीन्द्रियैः अहमेव न बद्ध अन्यदिति बुद्ध्यत्वमञ्जसा पुनश्चाविशते चेदः पुनश्चेदसि च प्रजः जीवस्य देह उभयं पुनश्चेदो मदात्मनः पुनश्चाविशच्चित्तम् आवीक्षमगुणसेवया गुणाच चित्तप्रभवा मात्र उभयन्ति चेत् जाग्रत् स्वप्न सुषुप्तं च गुणदः बुद्धिवृत्तयः तासां विलक्षणो जीवः साक्षित्वेन विनिश्चितः यर्हि संसदि बन्तो अयम् आत्मनो गुणवृत्तितः वैदर्यसुधो जह्यात् त्यागस्तत् गुणचेतसाम् अहङ्कारकृतं बन्धम् आत्मनः आत्मविपर्जितम् यच्च निर्वृत्य संसारचिन्तां दुर्यस्थितस्त्यजेत् यावन्नानात्तदि वंशो न निवृत्तेत हिक्तिभिः जगत्यर्पे स्ववन्नज्ञः स्वप्ने जागरणं यथा असत्त्वात् आत्मनो अन्येषमभावानं तत्कुदापिता तदुह हेतवश्चास्य पुरुषः स्वप्नदृशो यथा यो जागरे अनुक्षणधर्मिणो अर्थान् पुङ्क्ते समस्त करणे यदि तत्सदृक्षान् स्वप्न सुषुप्त उपसंहरति स एकः त्रिगीन्द्रियेशः एवं वृश्य गुणतः मनसस्त्रयवस्थां मन्मायः मयि कृतः इति निश्चितार्थः सञ्चित्य हार्तम् अनुमान सदुक्तिदीक्ष्णं ज्ञानासिनः भवति माखिल संशयातिम् ईक्षते विप्रममिदं मनसो विलासं दृष्टं विनष्टमधिलोलम् आलादचक्रम व्यक्त्यानमेकं गुरुदेव विवादिमाया स्वप्नस्त्रिता पुनर्विसर्गकृतो विकल्पः विष्णुतरः निवृत्तदृष्णस्तूष्णीम् अविर्निजसुखानुभवो निरीहः सन्दृशते क्वचयतीतम् अवस्तुपद्या त्यक्तं रमाय न भवेत् स्मृतिराणिपादात् देहं च नस्परम् अवस्थितम् उत्थितं वः चित्वा न पश्यति यतो अत्यकमत् स्वरूपम दैवादुपेदमुददैव देहं च नस्परम् अविस्थितम् उत्थितं वा चित्वा न पश्यति यतो अत्यकमत् स्वरूपम् दैवादुपेदमुददैव वसादुपेदं वासो यदा परिकृतम् अतिरामतान्तः देहो अभी दैववशगः खलु कर्म यावत् स्वारम्भकं प्रति समीक्षत एव सासुः तं सप्रपञ्चम् अधिरूढ समाधियोगः स्वप्नं पठन् भजते प्रतिबुद्धवस्तुः मयैतदुक्तं वो विप्रागुह्यं यत् साङ्ख्ययोगयोः जानितमा आगतं यज्ञं युष्मद्धर्मविवक्षया अहंयोगस्य साङ्ख्यस्य सत्यस्य तस्य तेजसः पारायणं यजस्रष्टः श्रियः कीर्तिर्दमस्य च मां भजन्ते गुणाः सर्वे निर्गुणं निरपेक्षकं सुहृदं प्रियमात्मनं साम्यसङ्गादयो अगुणाः इमे छिन्न सन्देहः मुनियः सनकादयः समाजयित्वा परिह भक्त्या प्रणत संस्तवैः धैर्यः पूजितः सम्यक् संस्थितः परमर्षिभिः प्रत्ययाय स्वगं धाम पश्यतः परमेश्वरः धैर्यं पूजितः सम्यक् संस्थितः परमर्षिभिः प्रत्ययाय स्वगं धाम पश्यतः परमेश्वरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे त्रयोदशाध्यायः श्री हरे नमः शिवश्रमः गोपिकाचूर्णस्मरणं गोविन्द गोविन्द जय जानिकान्तस्मरणं जय जय राम राम। श्री हरि नमः शिवश्रमः गोपिकाचूर्णस्मरणं गोविन्द गोविन्द जय जानिकान्तस्मरणं जय जय राम राम। आंजनेय स्वामी की जय राम राम। स्वस्ति प्रजाप्य परिपालय अंतर्न्यायेन मार्गेण महिमर्षः कोपराम्न सोमस्य नित्यं लोकाः समस्ताः सुखिनः भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना प्रकृते स्वभावतः करोमि यत् सकलं परस्मै नारायणे यति समर्पयामि। श्री राम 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 वासुदेव नारायण सर्व साधुमणि की जय। राम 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 राम।
सीतापति राम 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 ராம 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 பார்க்குறோம் எல்லாமே பகவானுடைய அம்சம் தானே. அது எல்லாருக்குமே ஸ்தோத்திரம் பண்ணணும். ராம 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 ராம
राम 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 श्री राम नाम संकीर्तन की जय। श्रीमद् भागवत भगवान की जय। राम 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 भागवत पुत्र बनीला सीतापति राम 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 श्री राम नाम संकीर्तन की जय। आंजनेय स्वामी की जय। सर्वसाल मंडी की जय। அதாவது இத்தோட வந்து 6வது நாள் பாராயணம் பூர்த்தி அடையுது. ரொம்ப சந்தோஷம். அப்பா ராம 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 ரொம்ப சந்தோஷம். ராம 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 அதாவது 7வது நாள் பாராயணம் நாளைக்கு பார்த்துக்கலாம். ராம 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 சொல்லுங்க ஸ்ரீராம். ராம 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 ஸ்ரீ ராமகிருஷ்ண அர்ப்பணிஸ்து. ராம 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 பூர்த்தி பண்ணிக்கலாம். ராம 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 ஸ்ரீ ராமநாத संगीत की जय। आंजनेय स्वामी की जय। सर्वसाल मंडी की जय। श्रीमद् भागवत भगवान की जय। राम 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 राम।